सीतापदे राम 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 ஸ்ரீமத் பாகவதத்தில் நாம் இப்போ 5ஆம் ஸ்கந்தம் பூர்த்தி பண்ணியிருக்கோம். இப்போ 6ஆம் ஸ்கந்தம் பாராயணம் பண்ணலாம். ராம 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 கோபிகா சிவனஸ்மன் கோவிந்தா கோவிந்தா. जय जानिकांत सुन जय जय राम राम. सकल साधु मंडली की जय. सकल साधु मंडली की जय. सकल साधु मंडली की जय. राम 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 राम. श्रीमद् भागवतम 6వ स्कंदम మొదటి అధ్యాయం పారాయణం వల్ల. ओम नमो भगवते वासुदेवाय. श्रीमद् भागवत महापुराण 6వ स्कंदः अथ प्रथमोऽध्यायः. राजोवाच निवृत्ति मार्गः कथित. आदौ भगवता यतः क्रमयोः प्रोक्तेन ब्रह्मणा यद संस्कृतिः यत् असंस्कृतिः ब्रह्मणा यत संस्कृतिः प्रवृत्तिलक्षणस्य त्रैगुण्य विषयो मुने यो असौल्येन प्रकृतेः गुणसर्ग पुनः अधर्मलक्षणा नाड़ः नरकश्चानुवर्णिताः मन्वन्तरश्च व्याख्यात आद्यः स्वयं भुवो यतः प्रियव्रत उत्तानपादोः वंशस्तच्चरितानि च देववर्ष समुद्रात्रे नद्योद्यान मणस्पतिन् तरामण्डल संस्थानं भागलक्षणमाणतः ज्योतिषाम विवरणं च यदेदम् असृजत् विभुः अधुनेह महाभाग यतीव नरः नानोक्तयातना नेय तन्मे व्याख्यातुमर्हसि. शिशुवाच अचैर्हैवापचिदिम यतां हसः कृतस्य गुर्जान् मणमुक्तिपाणिभिः ध्रुवं सवैप्रेत्य नरकानुपैति एकेतिता मे भवदस्तिक्मयातनः अस्मात् परिवास्विकपापनिष्कृतो यदेते प्रत्युरभिपत्यत आत्मना दोषस्य दृष्ट्वा गुरुलाघवं यदा विषक्तिकचिकित्सेद रुचां निदानवित्. राजोवाच दुष्टसताप्यं यत् पापं जानन्नप्यात्मनो अहितं करोति भोजो व्यवसः प्रायश्चित्तमदो कथं क्वचिन् निवर्तते अपत्रात् क्वचित् चरति तत्पुनः प्रायश्चित्तमदो अपत्रं मन्ये कुञ्जरशौचवत्. शिशुवाच कर्मनिष्कारो न ह्यात्यधिगमिष्यते यत् अवित्वत्ताधिकारित्वात् प्रायश्चित्तं विमर्शनं नाश्नतः पत्यमेवान्नं व्याधिः अपि भवन्ति. एवं नियमगतराजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण श्रमेण च तमेन च त्यागेन सत्यशौचाप्यं यमेन नियमेन च देहवाक्पुत्तिजं धीरा धर्मज्ञः सत्ययान् विदाः. शिवन्त्यहं महदपि वेणुकुल्मं विवाणलः केचित् केवलया भक्त्या वासुदेव परायणः अहं तुन्वन्ति कात्सेन निहारमेव भास्करः न तथा ह्यवान् राजन् पूयेत दवादिभिः यदा कृष्णार्पितप्राणः तत्पुरुषनिसेवया सतेचनो ह्ययं लोके पन्थक्षेमा बुधोभयः सुशीला साधवो यत्र नारायणपरायणः प्रायश्चित्तानि चेतनानि नारायणपरामुखं न निष्पणन्ति राजेन्द्र सुरागुम्बं विवाहकः सकृन्मणि कृष्णपदारविन्तयोः निवेशितं तद्गुणराघियैरिह अदे यमं पाशप्रदस्य तत्परान् स्वप्ने अपि पश्यन्ति हि चेतननिष्कृताः अदे यमं पाशुभृतश्च तद्बढान् स्वप्ने अपि पश्यन्ति हि चेतननिष्कृताः. अत्र च उदाहरन्ति यमं इतिहासं पुरातनं दूतोदानं विष्णुयमैः संवादस्थं निबोध मे अन्यकुब्जत्वजकश्चित् दास्यपति राजामलः नाम्ना नष्टसदाचारो दास्याः संसर्गदोषितः वन्द्यक्ष कैदेवश्चौर्यगर्हितं वृत्तिमास्थितः विप्रत्कुलमो असुचिः यातयामास देहिनः एवं निवसतस्तस्य लाडयाणस्य तत्सुतान् कालो अत्यकार महान् अष्टाशीत् आयुषसमाः तस्य प्रवयसः पुत्र दशदेशं तु यो अवमः बालो नारायण नाम्ना वित्रोशत इतो प्रशम स भक्तहृदयस्तस्मिन् अल्पके खलभाषिणी निरीक्षमाणस्थलेला मुमुदे जरडो प्रशम गुच्छणः प्रविपन् खादन् बालकस्नेहयन्त्रितः भोजगन् पायन् मूढो न वेदा हतमन्तकं स एवं वर्तमानो अग्निम मृत्तिकाल उपस्थितः मदिन् सकालतन ये बाले नारायणः वये स पासास्तां स्त्रीं दृष्ट्वा पुरुषं वृषधारणान् वक्रतुण्डान् भूत्वा आत्मानं नेदमाहदान् दूरे क्रीडनकासक्तं पुत्रं नारायणः वयं प्लाविदेन स्वरेणुच्चैः आजुहावाकुलेन्द्रियः दशम्यम्रियमाणस्य बृहद हरिकीर्तनं भर्तृनाम महाराज सर्वपार्षदा सहसा अपतन् विकर्षदान्ध्रहृदया दासीपति मजामलम यमपरिशान विष्णुदत्तः वारयामास रोजसा ऊचुर्निषेधितास्तांस्ते वैवस्वतपरत्सराः
के यूयं प्रतिशत्तारो धर्मराजस्य शासनम कस्यवा कुत आयातः कस्मादस्य निषेधते किं देव उपदेवा वा यूयं किं सत्यसत्तमः सर्वे पत्वलसक्षः पीतकौशेय वासुसः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः सर्वे चन्द्रोत्तमयसः सर्वे चारु चतुर्भुजः तनुनिषङ्गासि गदा शङ्खचक्राम्बुजश्रियः यशोविधिमरालोकाः कुर्वन्ति स्फेन रोचसा किमर्थम धर्मपालस्य किङ्करान्नो निषेधते श्रीसुगोवाच इत्युक्ते तद्यमतुदस्ते वासुदेवोक्तकारिणः तान् प्रत्युचुः प्रहस्येदं मेकलेखादिया गिरा विष्णुददावुचो योऽयं वै धर्मराजस्य यदि निर्देशकारिणः विरुद्धधर्मस्य नस्तत्वं यस्य धर्मस्य लक्षणं कथं सिद्धयते दण्डः किं वास्य स्थानमिप्सितं दण्डः किं कारिणः सर्वे आहुस्वित् कदिचिन्त्रणं यमदूतावुचो वेदप्रणिहितो धर्मख्याधर्मस्तत्विपर्ययः वेदो नारायण साक्षात् स्वयंभूरिते सुषम येन स्वदां यमे बाहवा अजय सत्त्वतमोमयः गुणधर्म क्रियारूपैः विपाप्यन्ते यदा ततम सूर्याग्निः कमरुद्गावः सोमखान् सन्ध्याहनि दिशः कं गुः कालो धर्म यदि ह्येते दैह्यस्य साक्षिणः यदि अधर्मो विज्ञातः स्थाणुदण्डस्य युज्यते सर्वे कर्माणुरोधिनः दण्डमर्हन्तिकारिणः सम्भवन्ति पत्राणि विपरीतानि चाणकाः आरणं गुणसंगो अस्ति देहवान् न ह्यकर्मकृत् येन यावान् यदा धर्मोपेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावत्तमुत्रद्वै यदह देव प्रबलास्तु त्रैविद्योपलप्यते बोधेशगुणवैचित्र्यात् तदान्यत्रानुमीयते वर्तमान अन्ययोः कालो गुणाभिज्ञापको यत एवं जन्मान्ययोर्यदत् धर्म अधर्म निदर्शनं मनसैव पुरे देवः पूर्वपूर्वं विपश्यति अनुमीमांसया पूर्वं मनसा भगवानजः तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वम् अपरम नष्टजन्म स्मृतिस्तदा पंचभिः कुरुते स्वात्तन पंचवेदाद पंचभिः एकस्तु षोडशेन त्रीण स्वयं शब्ददशो अश्नुते अदे दत्ते षोडशकलम लिंगम शक्तित्रयं महत् दत्ते अणुसंसदे में पुंसे हर्षशोक भयार्तितान् अजित षट्वर्गो नेच्छन कर्माणि कार्यते स्वशकार यवात्मानु कर्मण आचार्य मुख्यते न हि कश्चित् क्षणमविः जादुदुष्टत्या कर्म कृते कार्यते ह्यवशः कर्म गुणैः स्वापापिके बलात् तत्त्वा निमित्तमपि व्यक्तं भवत्युत यथा योनि यथा वचन स्वभावेन बलीयसा एष प्रकृतिसंज्ञनः पुरुषस्य विपर्ययः आसीत् स एव अचिरात् एष संगात् बलीयते अयं हि सर्वसम्पन्नः शैलप्रत्यगुणालयः तथा मृदतन्तः सत्यवान् मन्त्रविच्युचिः पूर्वाज्ञादिवृत्तायां गुर्वाज्ञादिवृत्तायां सुशोषनिर्हङ्कृतः सर्वबोधसहृत् साधुर्मितवाक् अणसूयकः एकदासु वनं यातः पितृसन्देशकृत्वजः आदाय तदा आवृत्तः फलपुष्पसमेत्कुशान् अदर्शकामिनं कञ्चिच्च सूत्रं सह भुजशया हेत्वा च मदमैरय मदाघोरिदयत्रया मत्तया वृषदन्निव्या विभेदं नरपत्रमं जेडन्तमणुखायन्तं हसन्तम् आनयान्तिके दृष्ट्वा तं कामलिप्तेन बाहुन परिरम्बिताम जहाम हृत्स्यवसम सहसैव मोहितः स्तम्भेनात्मना आत्मानं यावत् सत्त्वं यदा सुदम शशाक समादानम मनोमदनवेविदम तन्निमित्त स्मर व्याज ग्रहकृस्तो विच्छेदनः तामेव मनसा व्यायेन स्वधर्मात्मकरामः तामेव दोषयामास पितृयेन अर्तेन यावदा राम्येत् मनोरमहे कामहे प्रसीदेद यदा तथा विप्रां स्वपाद्याम् अप्रौढां कुलैव हरिविलम्बिताम विसर्जा अचिरात् पापः स्वैरिण्या अभाङ्गवित्ततिः यतस्ततश्चोपनिन्ये न्यायदो धनम भवारास्यः कुटुम्बिन्या कुटुम्बमन्तधिरयं यदस्वशास्त्रमुल्लङ्घ्य स्वैराचार्यादिगर्हितः आवर्तते चिरं कालम् अकायुरशुचिर्मलात् तद ज्ञानमदण्डपाणिः सखा संस्कृतकल्पिषं नेष्याम अकुतनिर्वेशं यत्र दण्डेन शुच्यते श्रीमद्बाहुदेव महापुराणे पारमहंस संहितायां षष्ठस्कन्धे अजामिलो उपाख्याने प्रथमाध्यायः श्रीहरिमशरणं गोविन्द गोविन्द आदत्विधि अध्यायः जय जानिकान्तस्मरण जय जय राम राम आंजनेय स्वामी की जय सकल साधु मंडली की जय राम राम
अथ तृतीयाध्यायः श्रीशुकोवाच एवं दे भगवद्गीतः यमदूता अभिभाषितम् उपदार्यात् तांसराजन् प्रत्याहुर्नैको विदाः यशोदूतवशो अहो कष्टं धर्मं दृशाम् अधर्मः स्पृशते सपम् यत्र अदण्डेषु अपापेषु दण्डो यैत्रेदे वृता प्रजानां पितरो ये च शास्त्रः साधवः समः यदि स्याद्देश वैषम्यं कं यान्ति शरणं व्रजः यच्चदाचरति शयान् इदर्शयान् तत्तदीहते स यत्प्रमाणं कुरुते रोगस्ततानुवर्तते यशङ्किसर आदाय लोकस्वपिति निर्वृतः स्वयं धर्मम् अधर्मं वा न हि भेद सदा पशुः स कथं यर्पितात्मानं कथमैत्रमचेतनम् यशम्बनीयो बोधनं सकृण द्रौक्तुमर्हति अयं हि कृतनिर्पेष जन्मकोट्यहासमपि यद्वाजहार विवशो नाम स्वस्तेन हरेः येदेनैव ह्यगुणो अस्य कृतं स्यात् अगनिष्कृतम् यदा नारायण यदि जगाद शत्रक्षरम तेन सराभ मित्रतक् ब्रह्मः कुरुतल्पकः श्रीराजपुत्रगो हन्त ये च पातिकिनो अपरे सर्वेषाम् अप्यकवदाम् इदमेव सुनिष्कृतम् नाम व्याहरणं विष्णो यदसत्विषयामतिः नाम व्याहरणं विष्णोः यदस्तत्विषयामतिः न निष्कृतैरुदितैर् ब्रह्मवादिभिः तथा विशुद्ध्यत्याह्वान् प्रजातिभिः यदा हरे नाम पतिरुदा हृदयस्तदुत्तम श्लोक गुणोपलम्बकं नैकान्तिकं तत्कृते अभिनिष्कृते मन दावति चेत सत्पदे तत्कर्मण कारणम् अभिप्सतं हरेः गुणानुवाद खलु सत्त्वभावनः अदिनमापणयत कृतशेष अघनिष्कृतम् यद भगवन्नाम म्रियमाण समग्रहित सांगत्य पारिहास्यं वास्तवं हेरणमेव वा वैकुण्ठनाम ग्रहणम् अशेष अगहरं विदुः पतितः स्खलितः भक्तः सन्तस्तप्त आहर हरि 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 इत्यावशेनः पुमानर्खर्यादनाम श्री हरिनाम संकीर्तन की जय। राम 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 हरि इत्यावशेनम् पतितः स्खलितः भक्तः सन्तस्तप्त आहरः हरि इत्यावशेनः पुमानर्खर्यादनाम पतितः स्खलितो भक्तः सन्तस्तप्त आहरः भक्तः सन्तस्तप्त आहरः हरि इत्यावशेनः पुमानर्खर्यादनाम गुरुणां च लघुने च लघुणां च गुरुणे च लघुने च गुरुणां च लघुणां च गुरुणे च लघुने च प्रायश्चित्तानि पापानां ज्ञातवक्तानि महर्षिभिः तैस्तानि यहानि भूयन्ते दबदान चपादिभिः न अधर्मजं तत्रधियं तथापि शाङ्करी सेवया अज्ञानात् तद्वा ज्ञानात् उत्तमश्लोकनाम यत् सङ्गीतितमहं पुंसः हेदेतो यदा नरः यदा कथं वेद्यतमम् उपयुक्तं यदृच्छया अजानदाप्यात्मगुणं कुर्यान्मन्त्राप्युदाहृतः श्रीशुकोवाच एवं सुविनिर्णीय धर्मं भागवतं प्रभः तं यां यपासा निर्मुच्यः मृत्युरवमुचन् यदि प्रत्यादः यात्वा यमान्तिके यमरक्ते यतः सर्वम् आचक्षुररिन्तम तजः पासात् बलिर्मुक्तो गदभिः प्रकृतिं गतः पवन्ति सरसा विष्णुः किङ्करान् दर्शनोत्सवः तं विपक्षम् अभिप्रेत्य महापुरुष किङ्कराः सकसा पश्यतस्तस्य तत्र अन्तर्तदिरे अनुजय अजामलाप्यदागन्य तोदानमेव कृष्णयोः धर्मं भागवतं सत्यं त्रैविध्यं च गुणाश्रयं भक्तिमान् भगवत्याशु माहात्म्य श्रवणात् हरेः अनुदाव महानासीत् स्मरदो अशुभमात्मनः अहो मे परमं कष्टम् अभूत् अभिजिदात्मनः येन विप्लावितं ब्रह्म वैशल्यं जायते आत्मना दिग्मां विगतहितं सद्यदुष्कृतं कुलगज्जलं यत्ता बालं सदिन्यो अहं सदापम् असदिमहं दत्तावणात् पितरः अन्यवन्तो तपस्विनः अहो मयादना त्यक्तौ अकृतज्ञेन नेच्छवत् सोऽहं व्यक्तं पदिष्यामि नरके वृषधारणे धर्मज्ञ कामिनो यत्र विन्दन्ति यमयातनाः किमिदं स्वप्नाः स्मित् साक्षात् दृष्टिमिहात्पुदम् क्व याद अत्यदे ये माम जगर्षन् पाशुपाणयः अतिते क्व गदा सिद्धश्चत्वारश्चारुदर्शनः यमो चयन्नीयमाणं पद्मः पाशैरथो भुवः आदाविमे दुर्भगस्य विबुधोत्तम दर्शने भवितव्यं मङ्गलेन जैनात्मे प्रसिद्धति अन्यथा म्रियमाणस्य नासुचर्वृषलीपतेः वैकुण्ठनाम ग्रहणं जिह्वा भक्तिमिहार्हति क्व चाहं केतवः पापब्रह्मक्ननिर्वत्रवः क्व च नारायण इत्येतत् भगवन्नाम मङ्गलम् सोऽहं तथा यदिष्यामि यदा चित्तेन्द्रियाणि लः यदा न भूय आत्मानम् अन्ते तमसि मज्जये आत्मानम् अन्ते तमसि मज्जे यदा न भूय आत्मानम् अन्ते तमसि मज्जये विमुच्यतमं बन्धम् आवित्य कामकर्मजं सर्वभूत सुहृच्छान्त मैत्रः करुण आत्मवान् मोचैकस्तम् आत्मानं योषिन् मय्या आत्ममय्या क्रीडितो यदि यैवाहं क्रीडामृते वादमः मम हमिति देहादौ
हित्वामित्यार्थ अतदीर्मदिम दास्य मनो भगवती सत्त्वं तत्कीर्तनादिभिः श्रीशुवाच यदि जातः सुनिर्वेदः क्षणसंख्येन साधुः गङ्गाद्वारम् उपेयायः मुक्तसर्वाणपन्तनः स तस्मिन् देव सत्र आसीन यो हमाश्रितः प्रत्याहृतयन्त्रिय रामो योजमण आत्मने तदो गुणस्य आत्मनं वियुज्य आत्मसमाधिनः योजः भगवद्धाम्नि ब्रह्मज्ञानोपमात्मनि यस्य उपारद तस्मिन् अत्रक्षित पुरुषान् पुरः उबलप्तान् प्राक्पवन्ते सरसात्वजः हित्वा हरे वरं तीर्थे गंगायम दर्शनादनु सत्य स्वरूपं च हे भगवत् पार्श्वपत्य नाम साघं विहाय स विप्रह महापुरुषगिरिः हैम विमानमारुह्य ययो यत्र श्रियपदिः एवं स विप्लावित सर्वधर्म दास्यः पदिः पतितो गर्हिकर्मणा निबध्यमानो निरयत् हदप्रदः सत्य विमुक्त भगवन्नाम कृष्णन् आद परम कर्म निबन्ध धर्म मुमुक्षरं तत्पतीर्थ पदानि कीर्तनात् न यत् पुनः कर्मसु सज्जते मनोः रजस्तमोक्षं कलिनं तदो अन्यथा एवं परमं मुख्यम् इतिहासम् अगापहं शृणुयात् क्षत्रिया युक्तो यश्च भक्त्यानिकेतयेत् नवेशनर्घं यादि नेक्षितो यमककरैः नवेशनर्घं यादि नेक्षितो यमककरैः यद्यप्यमङ्कुलो मत्यो विष्णुलोके महीयते म्रियमणोहरे नाम गृह्णन् पुत्रोपचारितम् अजामिलोऽप्यकात्ताम किं पुनः क्षत्रिया गृह्णन् श्रीहरे नमः शं गोविंद गोविंद। अथ तृतीय अध्याय साजुवाच निसंजते भास्वबड़ो वर्णितं प्रत्यह किं तान् यदि धर्मराजः एवं हदक्त्यं विहतान् मुरारे ऐदेशिकै यस्य वसे चलो अयं यमस्य देवस्य न दण्डपङ्कः कृतश्चनस्य श्रुतपूर्वासीत् एतन्मुनिः पृच्छति लोकसंशयं न हि त्वतन्ये इति मे विनिश्चितं। श्रीशुकोवाच भगवत्पुरुषै राजन् यां यः प्रतिहतत्यमः पदिं विज्ञापयामासुः यमं संयमने पदिं समदवचो कति सन्देह का शास्त्र जीवलोकस्य वै प्रभुः त्रैविध्यं गर्भतः कर्म बलाभिव्यक्ति हेतवः यदि स्युर्बहवो लोके शास्त्रारोह दड्डदारिणः कस्य स्यादं न वा सास्यत् प्रत्यश्चामृतम् एव वा किन्तु शास्त्रबहते स्यात् बहुनामिह कर्मिणां शास्त्रत्वम् उपचारो हि यदा मण्डलवर्तिनाम् अतस्तं एकबोधानं से स्मरणम् अधीश्वरः शास्त्रदण्डतरः नृणम् शुभाशुभ विवेचनः तस्य ते विहदो दण्ड नरलोके वर्तते अधुनः चतुर्भिरात्मतैः सिद्धिराज्ञा दे विप्रलम्बितः नियमनं तथा देशात् अस्माभिर्यातनागृहान् विमोचयन् पादिकिनं त्यक्त्वा पाशान् प्रसह्यते तांसे वेदमिच्छामहो यदि नः मन्यसे क्षमं नारायण इत्यभिहिते मा वैः इत्यायुर्त्रुदम् मापैरित्यायुर्त्रुदम्। शिशुवाच मापैः इति आयुर्त्रुदम्। शिशुवाच इति देवः स आवृष्ट अजा संयमनो यमः प्रीतिः स्वददान् प्रत्याह स्मरणे पादाम्बुजं हरेः यमोवाच परो मदन्ये जगतस्तत्सुषश्च बोधं प्रोदं फलवत्यत्र विश्वम् यदं सदा अस्यः स्थितिजन्मनाशा अस्योतपत्ति यस्य पशेच्च लोकः य नाभिर्वाचिः जनान् निचायम बध्नाति दान्त्यामिव नामभिर्गाः यस्मै बलिं दयिमहे नाम कर्म निबन्तपत्ताश्चगिता वहन्ति अहं महेन्द्रो निरुतिः प्रचेतः सोम अग्निश पवन अर्को विरिञ्चः आदित्य विश्वे वसव अद सात्यां भरद्गणारुत्रगणा ससिद्धः अन्य च ये विश्वसुजो अमरेश प्रक्पातियो अस्पष्टरजस्तमस्कः यस्य हिदम न विदुः स्पष्टमायः सत्त्वप्रधान अविप्यम् अदन्ये यं वैनः मनसासुभिर्वा तदा गिरः वासुकृतो वचक्षते आत्मानमन्तर्हृदि सन्दमात्मनां चक्षुर्यदि अकृतयस्ततः परम तस्यात्तदन्द्रस्य हरेरधीशितुः परस्य मायाधिपतिर्महात्मनः प्रायेण दूता इह वै मनोहराचरन्ति तत्रोपगुणस्वभावः बोधानि विष्णुः सुरभोजितानि दुग्धशलिङ्गानि महात्भुतानि रक्षन्ति तद्भक्तिमदः परेभ्यः मत्तश्च मध्याह्नद सर्वदश्च धर्मं च साक्षात् बहु प्रणीतम् न वै विदुर्दृशयो नाभिदेवः न सिद्धमुख्या असुरमनुष्यः गोदश्च विद्याधरचारणातयः स्वयंवरार्धशम्भुः कुमार कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्भयासिकिर्वयं पादशेते विजानीमो धर्मं बाहुपदं बडाः
गुह्यं वशत्तन्तर्बोधव्यं ज्ञात्वा अमृतमश्नुते यदा वने बलोक्यस्मने पुंसां धर्मः परस्तुतः भक्तियोः भगवति तन्नाम ग्रहणादिभिः नामोच्चारणमाहात्म्यं हरे पश्यति पुत्रकः अचामिलापि येनैव मृत्युभाषात् अमुच्यते एतावदारम् अगर्निष्करणाय पुंसां सङ्कीर्तनं भगवतो गुणकर्मणाम्नां विकर्ष्य पुत्रम् अहवान् यत्ताचामिलाभिः नारायणेति म्रियमाणयाय मुक्तिम् आयन वेद तैतं न महाजनो अयम देव्यः विमोहितमदिर्बद माययालम रय्यं जडे कृतमदिर मधुपपुष्पितायम वैदानिके महति कर्मणि युज्यमानः एवं विमृश्य सुधियो भगवत्यनन्ति सर्वात्मना विदुतते खलु पापयोगम् ते मे न दण्डवर्तन्त्यत यत्यमेषां स्यात् पादकं तदभिहन्ति दुर्गायवातः दे दे देवसिद्धपरिगीत पवित्रगादा ये सा तपः समत्रश भगवत्प्रपन्नः तान् न वसीतत हरिर्कदा कदयापि गुप्तान् नैषां वयं न च वय अयः प्रभवाम दण्डे प्राणानयत्वम् असुतो विमुखान् वोहन्त पातारविन्त महरन्तरसात् अजस्रम निष्कञ्चने परमहंसकुलैः प्रसक्ते दृष्टान् गृहे हृदयवत्मने बद्धदृष्टान् यक्मण भक्ति भगवत् गुणनामधेयं चेतस्य न स्मरति तच्चरणारविन्दं कृष्णाय नो न वदि यच्चर एकतापि तान् आनयत्वम् असुतो असद विष्णुकृत्यां तक्षं जतं स भगवान् पुरुषः पुराणः नारायण स्वपुरुष यत् असत्कृतं नः स्वानामहो न विदशम असिताञ्जले नमः शान्तिर्करी यस्य नमः पुरुषाय पुम्ने अस्मात् सङ्कीर्तनं विष्णु जगन् मङ्गलमां हसाम् अहतामपि कौरव्य विद्योैकान्तिके निष्कृतिमे स्वन्पदं प्रणतां बीजान् उत्तामानि हरिर्मुहुर्गो यदा सुजातया भक्त्या सत्यनात्मा ददातिभिः कृष्णाङ्ग्रे कृष्णाङ्ग्रे बत्तमधुलिन् न पडविशिष्टमाया पुण्यसितमदे विचनापहेषु अन्यस्तु कामहदात्मरज प्रमाष्टुम् ईषेद कर्म यदि एव रजपुणः स्यात् एतं स्वपत्र कथितम् भगवन् महित्वं सत्सत्य विस्मित दिगो यमकृकरास्ते नैवाचिताश्रय जन्म प्रतिसङ्गमाणा द्रष्टुम् स विप्यति तद प्रकृति स्म राजन् इतिका समीमं गुह्यं भगवान् कुम्भसम्भवः हरयामास मणि आसीनो हरिमत्स्यसेनः हरिमत्स्ययन् श्रीहरि नमः भगवद् गोविन्द गोविन्द अदशतुर्थाध्यायः अदवच देवासुरनृणां सत्त्वनागाणां मृगपक्षिणां सामसिकस्थया प्रोक्तो यस्तु स्वायम्भुवे अन्तरः तस्यैव व्यासमिच्छामि ज्ञातुं ते भगवन्ने यदा अनुसर्गं यदा सत्या ससज्ज भगवान् परः सुतवाच इति सम्प्रश्नमाहन्य राजर्षिर्बादरायणिः तदनञ्च महायोगे जगादमणि सप्तमाः श्रीशुभवाच यदा प्रचेद सहस्पुत्रः दश प्राचीनबर्हिषः अन्धसमुद्रात् उन्मक्ना तदृशुष्कां त्रमैर्वृदां त्रमेभ्यः कृत्यमाणास्ते दवो देवी दमन्यवः मुगतः पायमक्तिं च ससृजस्तद्दक्षया प्राप्य निर्दह्यमाणाय मानस्तान् अपलप्य गुरुत्वः राजवाच महान् सोममन्यं प्रसमयन्निव मातृमेभ्य महाबाहदेनेभ्य द्रोक्तमर्हतः विवर्तयिष्यवो योऽयं प्रजानां पदयस्पृदाः अहो प्रजापदे पदे भगवान् हरिरभ्यः वनस्पतिन् वोषधीश्च ससज्जमिषं विभुः अन्नं चरणमचरः स्यपतः पातचारणम् अहस्तयुक्तानं त्रिपदं च चतुष्पदः प्रियं च पित्रान् वादिष्टा देवदेवेन चाणकः प्रजासत्ताय हि कदमवृक्षान् निर्दग्धुम् अर्हते आदिष्टद सतां मार्गं गोपम् यस्य देविदम पितरः पितामहेनापि दृष्टन्वः प्रपितामहे त्वगाणं पितरः पन्तदृशपक्ष्ण स्त्रियापदिः पदिप्रजानां तृक्षणम् ऋह्यज्ञानं बुधस्वहृत अन्तर्देहेषु बोधानम् आत्मा आस्ते हरिरेश्वरः सर्वन्तिष्ठिम् आयुक्षत्वं एवं वस्तोषितो सहसौ य समुत्पदितं देह आगासानं मन्युं मुल्पणम् आत्मजिज्ञासया यश्चेत् स गुणान् अधिवर्तते अलं दक्ते त्रमे दिनहि विलाणम शिवमस्तु वः वार्षिकेशा वराखण्डः पत्नित्य प्रतिगृह्यताम् विद्यामन्त्र्य वरालोहम कन्याम् अप्सरसीम नृप सोमराजा अयो तत्पादे धर्मेण उपयुपयेमिदे तेभ्यस्तस्यं समकुपत्र दर्शः प्राचेतसत्किलः यस्य प्रजा विसर्गेण लोक आबुरिदास्त्रयः यदा ससर्ज बोधानि दक्षोदहित्रवत्सलः वेदसा मनसा चैव तन्ममावहित शृणु मनसि वासितत्तु पूर्वं प्रजापतिरिमा प्रजाः देवासुरमनुष्यादिन्नव स्थलजलोकसः तमं ब्रह्मितमालोक्य प्रजासर्गं प्रजापतिः विन्द्यापादान् उपव्रज
स आचरते दुष्करं तपः तत्रागमशरणं नाम तीर्थं पापहरं परम अस्पृश्य अनुसवणम् तपसा दोषयत् हरिम् हस्तशिष्टांशकुख्येन भगवन्तं अतोक्षजं दुःख्यं तदवितास्यामि अस्य दुष्यत् यदो हरिः प्रजापतिवाच नम पराय अविदितानुभूतये पुनः त्वयापास निमित्तपन्तवे अदृष्टब्राह्मणे गुणतत्त्वबुद्धिभिः निवृत्तमदमानाय तदे स्वयं भुवे यस्य सदख्यं पुरुष अवेदि सख्यो सखाय वसन संवसत पुरे अस्मिन् पुनः यदा वर्णः व्यक्तदृष्टेः तस्मै गणेशाय नमस्करोमि देहो असव अक्ष मनवबोधमात्रः आत्मानमन्त्यं च विदुः परं यत् सर्वं पुमान् वेद गुणं च तक्तः न वेदः सर्वज्ञम् अनन्तमीडे यतो बरामः मनसो नाम रूपस्य दृष्टस्मृति सम्प्रमोषात् ये देखे बलया स्वसंस्तयः हंसाय तस्मै सुचिसत्मने नमः मणिषिणान्तर्हृतिः सन्निवेशितम् स शक्तिवेदनागविश्च त्रिविद्भिः अग्निम यदः दारुणि पञ्चदश्यम् मणिषया निष्कर्षन्ति गूढम् सवेः मम अशेष विशेष माया निषेध निर्वाण सुगानुभूतिः स सर्वनाम सचः विश्वरभः प्रसीदताम् अनिरुक्तात्मशक्तिः यच्चनिरुक्तं वचसा निरूपेदम् धियाक्षभिर्वा मनसा वोदत यस्य मा बोधस्वरूपं गुणरूपं हि तत्तत् सभिः गुणावाय विसर्गलक्षणः यस्मिन् यतो ज्ञान च यस्य यस्मै यच्चयो यदा कुरुते कार्यते च परावर्षं परमं प्राकृतप्रसिद्धं तत् ब्रह्म तत् यद्रानन्यदेकं यच्छक्तयो वदनं वादिनां वैः विवादसंवादभुवो भवन्ति कुर्वन्ति यशेषं मुखरात्ममहं तस्मै नमो अनन्तगुणाय भुम्ने अस्ति नास्ति च वस्तुनिष्ठयोर्यकस्तयोर्भिन्न विरुद्धधर्मयोः अपेक्षितं किञ्चन योगसाङ्ख्ययोः समं परं क्षणगुणं बृहत्तत् यो अनुग्रहात् भजतं पादमूलम् अनामरूप भगवान् अनन्तः नामानि रूपाणि च जन्मगर्भभिः पेजे स मह्यं परमः प्रसीदतु एवं प्राकृतज्ञानपदैर्जनानां यदा स्वयं देहगतो विपादि यदा नरः पार्थिवमाश्रितो गुणः स ईश्वर मे गुरुदां मनोरथम् शेषगोच इदस्ततः संस्तवतः स तस्मिन् अहमशने आविरसतु गुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुवर्णांसे प्रलम्बाष्टमहाभुजः सक्कसङ्गासि चर्मेषु धनुपाश गदाधरः पीतवास गणश्यामः प्रसन्नवदने क्षणः वनमाला निवीताङ्गो असत् श्रीवत्सकौस्तुभः महागिरिडखड्गः स्वर्णमकरकुण्डलः काञ्चाङ्गुलीये वलयः नोबराङ्गदभूषितः त्रैलोक्यमहनमरूपं बिभ्रत त्रिभुवनेश्वरः ततो नारदनन्ताच्यः भाषतिः सर्वयोधभिः स्तूयमनः सिद्धगन्धर्वचारणिः रूपं महदाश्चर्यमविशक्ष्यागद सात्वसः अनामदन्तवत्तभूमो प्रहृष्टात्म प्रजापतिः न किञ्चनोदीरयितुम् अशकत् यव्रयामुदा आपरितमणद्वारे हृदिन्य इव निचरैः तं तथापनतं भक्तं प्रजाकामं प्रजापतिमुविद्धः सर्वभूतानां वितमः जनार्दनः श्रीभगवानुवाच प्राचेतस महाभागः संसिद्धस्तपसा भवन् यच्छत्रया मत्परया पये भावं परं गतः यदहं ते प्रजानाथः यत्ते हास्योद्ब्रह्मणं तपः अमेष कामभूतानां यत् भूयासुरविभूतयः ब्रह्मा भवः भवन्तश्च मणवः विभूतेश्वरः विभूतयो मम खेदः भूतानां तत्पूतिहेतपः तवो मे हृदयं ब्रह्मस्तनुर्विद्या क्रिया आकृतिः अङ्गानि तदव जाता धर्म आत्मा सबक्स्वरः अहमेवासमेवाग्रे नान्यत् किञ्चान्तरं बहिः संज्ञानमात्रमव्यक्तं प्रसुप्तमिव विश्वतः मयि अनन्ते गुणतः गुणविग्रहः यदा आसीत् ततः प्रयावात्यः स्वयंभुः समुत्तजः स वै यदा महादेव मम द्विजोपब्रह्मितः यन्मेन किलम् इवात्मानम् उद्यतः सर्वकर्मणि आदमे अभिहितः देवस्तव अलप्यत दारुणम् नव विश्वसुजयुष्मान् येनादौ असृजत् विभुः एषा पञ्चजनस्याङ्ग लिखिताभिः प्रजापतिः आसक्ति नाम पत्नीत्वे प्रजेश प्रतिगृह्यताम् यदुन व्यवाय धर्मस्त्वं प्रजासर्गमिमं पुनः यदुन व्यवाय धर्मिण्यां भूरिषभाविष्यसि तत्र अधस्तात् प्रजा सर्वः मिथुनी भूय मायः मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिमे श्रीशुकोवाच इत्युक्तः मृषदस्तस्य भगवान् स्वभावनः स्वप्नोपलब्धार्थ इव तत्रैव अन्तर्तते हरिः श्रीहरि नमः शंसनः गोपिकार्जुनस्मरण गोविन्द गोविन्द अथ पञ्चमोऽध्यायः श्रीशुकोवाच तस्यां च पाञ्चजन्यां वै
कृष्णमायो प्रमिद हर्यस्व संज्ञान आयुधम हर्यस्व संज्ञान आयुधम पुत्रानाजनयत्ते पुत्रानाजनयत्ते विभुः अप्रतिक धर्मशीलस्ते सर्वे दाक्षायण रभः पित्रा प्रक्ता प्रजा सके प्रदेश में प्रयुद्ध में अत्र नारायण सरस्थितम सिंधु समुद्र इह कंकमो यत्र सुमहन् मुनिसिद्धे निषेविदम तत्वस्पर्शनादेव विनित्वदमलाशयः धर्मे पारमांशे च क्रोधोत्पन्नमदयो अभ्युदयः देवरेदव वक्रं पित्रादेशेन यन्त्रिताः अजाविवर्तयो यत्तान् देवर्षिस्तान् तदसः उवाच चात हर्यस्व कथं सक्ष्यते वै प्रजाः अतुष्पान्तमभवो योयम बालिशापद पालकाः तदैकपुरुषं राष्ट्रं कुलम चातुष्ट निर्गमम् अहुरोपां प्रियं चापि पुमांसं पुंसलीपदिम् नदीमुभयतो वाहं पंचात्पुदम मौगृहम क्वचितं समचित्रकदम शौरभव्यम स्वयं भ्रमिम कदम स्वपितरा देशम अविद्वांसो विपश्यतः अनुरूपम अविज्ञायः अहो सर्गं करिष्यत शिशुवाच तन्निसंयाद हर्यस्व औत्पत्तिक मनीषया वाचकुलं तु देवर्षे स्वयं विमम ऋषोद्धिया वो क्षेत्रं संख्यं धनादिः दशमन्तलम् आतुषतस्य निर्माणं किमासत्कर्मभिर्भवेत् एक एवेश्वरस्वर्यो भगवान् शास्त्रयो परः सद तमातुष्पापमं पुंसः किमासत्कर्मभिर्भवेत् उमा नैवेदि यद्गद्वा बलस्वर्गं ददुकदो वेदा प्रत्यग्धामाविदः किमासत्कर्मभिर्भवेत् नानालोभात्मनः बुद्धिः स्वैरिणीव गुणं ददा तन्निष्ठमहदस्यः किमासत्कर्मभिर्भवेत् तत्सङ्कल्पंसिदैश्वर्यं संसारन्तं कुर्या उपाद्यवत् तद्गतिर् अबुधस्यः किमासत्कर्मभिर्भवेत् सृष्ट्यब्जयगरीं मायां वेलाघोलान्तवेगिताम् अतस्य तमभिज्ञास्य किमासत्कर्मभिर्भवेत् पंचविंशति तत्त्वानां पुरुष अद्भुततर्पणम् अध्यात्म अबुधस्यः किमासत्कर्मभिर्भवेत् ऐश्वर्यं शास्त्रमुत्सृज्य बन्धमोक्षान् दर्शनम् विविक्तपदमज्ञाय किमासत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वनिष्कर्ष यज्जगत् स्वतन्त्रम् अबुधस्यः किमासत्कर्मभिर्भवेत् शास्त्रस्य पितरादेशं यौनभेद निवर्तकम् कथं तदनुरूपाय गुणविषम्योपक्रमेत् यदि व्यवस्थितराजन् हर्यस्व एकचेति सहाय परिवेस्तम परिक्रम्य पन्थानाम् अनिवर्तनम् स्वरब्रह्मणि निर्बाधय ऋषिकेश पतां पुजे अखण्डं चित्तमावेश लोहनानि चरन् मुनिः नाशं संयोगत्राणां नारदाचेर सारिणाम् अन्वतप्यत शोचन सुप्रजस्त्वं सुचां पदम स भूयः पाञ्चजन्यायाम् अजेन परिसन्तितः वत्सानजनयत् दक्षः सबलास्मान् सहस्रशः देभिः पित्रा समादिष्टः प्रजासर्गे हृदवृतः नारायण सरो दक्षिण यत्र चित्तः स्वपूर्वजः तत्पुष्पशनादेव विनित्वतमलाशयः जपन्त ब्रह्म परमं देवस्ते अत्र महत्तर तपः अभक्षः स्वादिशमासान् अधिचित् वायुभोजनः आराधयन् मन्त्रविम अप्यस्यन्त यतस्पतिमे ओं नमो नारायणाय पुरुषाय महात्मने यशत सत्वतिष्ठाय हंसाय धीमहि दितानपि राजेन्द्र यदि सर्गदियो मुनिः कुवेत्यनार्थप्राह वाचगोलानि कुर्वत् दाक्षायणः संसर्गः गदतो निगमं मम अन्विच्छादा अणुपदवीं प्रातॄणं प्रातृवत्सलाः प्रातॄणं प्रयाणं प्रात यो अनुतिष्ठति धर्मवित् स पुण्यवन्तुः पुरुषो महद्भिः सगतो मोदधिः एतावदुक्त्वा प्रयो नारदो अमोघदर्शनः देवभिः चान्वगमन् मार्गं भ्रातॄणामेव मारुषः सदृक्षणं प्रतीक्षणं फलस्यानुपदं कथाः आत्यापिते निवर्तन्ते पश्चिमा यामिनीरिव एतस्मिन् काल उत्पादान् बहून् पश्यन् प्रजापतिः पूर्ववन् नारद कृतपुत्रनाशम् उपाशृणोते शुक्रद नारदायासु तत्र शोकविमूर्छितः देवर्षिमुपलभ्याः प्रसादस्फुरिदातरः अक्षवाच अहो असाधो साधनम् साधुलिङ्गेन दास्तया असात्वकार्यम् अर्भागान् असात्वकार्यार्भगानां यक्षोर्मार्ग प्रदर्शितः त्रयस्त्रिभिर् अणुमुक्तानां ऋणस्त्रिभिर् अमुक्तानां मीमांसितकर्मणां ऋणस्त्रिभिर् अमुक्तानां मीमांसितकर्मणां इत्यादः शेषपापः लोकयोरुभयोः कृतः एवं तम नरणक्रोशो बालानां मदिभित्हरेः पार्षदमध्ये सरसि यशोः दर्भत्रभः नरः पाकपदा नित्यं भूतानुग्रहकातराः हृदयत्वं सौहृदग्नं वै
वैरंगरम अवैरिनम वैरंगरम अवैरिनम यत्पुंसां विरागः स्यात् तो यः केवलिना वृषा मन्यसे स्केत्युपशमम स्नेह पाशनिकन्दनम ताणुपयन्न जानामि अमान विषय दीक्षताम यद्व्यतिदे स्वयं तस्मन्न ततः भिन्नतिः परिः यन्नस्तं कर्मसन्तानं साधनम गृहमेदिनम तदवानसि तद्वशः विप्रियं तद्पश्यदम तन्दकृत्तन यन्नस्तम आवत्रम आचर्य पुनः तस्माल्लोकस्य ते मूढः न भवेत् ब्रह्मदः पदम शिशुकोच परिचक्राः तद्बाणमनार्थः साधुसम्मतः एतावन् साधुपादो हि दीक्षेते स्परः स्वयं श्री नमः शंशभः गोविंद गोविंद गोविंद। अथ षष्ठाध्यायः श्रीशुकोच तदप्राचेत स्व आसिक्त्याम् अनुनीय स्वयं भुवः षष्ठं सञ्चरयामास दुहितृः पितृवत्सलः तथा धर्माय कायन्दोर्दृशद त्रिनव तत्त्ववान् भूताङ्गिर कृशास्पुभ्यो ते दाक्ष्याय चापरः नामधेयान् अमुषं सापत्यानं च मे शृणुः व्यासम प्रसृति प्रसवेर्लोभा अपरिदास्त्रयः बाणलब्धः कबुजामीर् विश्वा साध्या मरुत्वती वसुर्मुहूर्त संकल्प धर्मवत्यः सुतान् शृणु बाणस्थः देवऋषभः यन्त्रसेनस्ततो नृपः विद्योतः आसील्लम्बायस ततश्च स्तनयत्नभः खगोपः कुसङ्गडस्तस्य कीकटस्तनयो यतः भुवो दुःखानि जामेयः स्वर्गो नन्दिस्ततो अभवत् विश्वदेवस्तु विश्वायः प्रजंस्थान प्रचक्षते सात्यकणस्तु सात्यः अर्थसिद्धिस्तु तत्सदः मरुत्वंश जयन्तश्च मरुत्पत्यम बभूवदहो जयन्तो वासुदेवंश भुवेन्द्र इदीयम वेदहो मौहूर्तिका देवगणः मुहूर्तायाश्च जक्तिरे देवैः कालं प्रयच्छन्ति बोधनम स्वस्वकालजं संकल्पायाश्च संकल्पः कामसंकल्पश्च स्मृतः वसव अष्ट वसव पुत्रास्तेषां नामानि मेषुणः द्रोणः प्राणः ध्रुवः अर्कुः अक्षरदोषो वसुर्विभावसुः षोडशाभिमदेः पत्न्यः हर्षशोक भयादयः प्राणस्योर्जस्पति भार्या सह आयुः पुरोजवः ध्रुवस्य भार्यः विविधपरः मार्गस्य वासना भार्यः पुत्रस्तशातयः स्फुटाः अक्षरभार्या वसुर्धारा पुत्र द्रविणखादकः स्कन्दश्च कृत्तिका पुत्रो ये विशाखतयस्ततः दोषस्य सर्वरे पुत्रः शिशुमाला हरिकरः वसुराङ्गिरसि पुत्रो विश्वकर्मा कृतिपतिः पदो मनुश्चाक्षुषो आवत् विश्वे साध्य मनोसुतः विभा वसुर असुदोष शिष्टम रोषिषमादम पञ्चयामादबोधानि येन च कृतिकर्मसु स्वरूपासूद बोधस्य भार्या रुत्रंश्च कोडिशः रैवतो अजो भवो भीमो वाम उक्रो वृषागभिः अधिकपादैर्बुद्ध्यम् अजय पादिर्बुन्त्यो बहुरोभो महानिति रत्रस्य पार्षदाश्चान्यः घोरः बोधविनायकः प्रजापतिरङ्गिरसः स्वधा पत्नी पितृन्नद अदर्वाङ्गिरसम वेदम पुत्रत्व चाहुरत्व सति कृशास्वाशिषि वाजयम त्र्यम्बकेशम अजय जनत् दिशनायम वेदशिरोः विदेवलम वैनं वनम राक्षस्य वरदः खतुः पतङ्गी यामिनी दिच पदंगी असुद बदगान यामिनी सलबाणद सलबाणद सुवर्णासुद गरुडम साक्षात् एकतेन सवाहनम सूर्यसुद मनोरम सूर्यसुद मनोरम च खतुर्नागन अनेकशः कृत्तिकादीनि नक्षत्राण्यन्तो पद्यस्त भारतः दक्षसावतसो अणवत्यस्तासु यक्ष्मग्रहात्तिदः गुणप्रसत्यतं सोमः कलालेभे धक्षयतितः शृणुनामानि लोहणं मातृणं शङ्कराणि च अध कश्यप पत्नीनम यत् वसुतमिदं जगत् तिथिर्तनुः काष्ठ अरिष्ट सरसायिला मुनिक्रोधवशात् अमलासुरभिः सरसादिभिः तिमिर्यादो गणः आसन्न स्वापतः सरमासुदः सुरभिर्महिषागावो ये चान्यत्रिषभा ताम्राय स्यन तत्रात्यः मुनिरप्सरसां गणाः तन्दशोकादयः सर्व राजन् क्रोधवशात्मजः हिलाय बूरुः सर्वे ज्ञाततानाश्च सौरसः हरिष्टायाश्च गन्धर्वः काष्ठाय त्वेषवेतराः सदा धनुर्येकषष्टिस्तेषां प्रादानिकान् शृणु
ते मत संबल अरिष्ट हयक्रीव विभावस अयोमुख संगशिरा सर्वाणु कपिलारुण पुलमः वृषभल्वाच एक चक्राणुदावण धूम्रकेशविरवाक्षो विप्रचित्तिश्च दुर्जयः सर्वाणः सुप्रभं कन्यामुवाह नवचिकिल वृषभन्वनस्त सन्मिष्टम यदि नाहसो बलि बलि वैश्वानरसदहो याश्च सदसश्चारु दर्शनः उपदानपि हयशिरो उपदानपि हयशिरा बुलामः कालगा यतता उपदानपि हिरण्यक्षः क्रदुर्हयशिराम ध्रुव बुलामं कालगं च ते वैश्वानरसदे तुकः उभयमे अधः भगवान् कश्यपः ब्रह्मचोदितः पौलमः कालिके यश्च दानवः युतशालिनः तयोः षष्टिसहस्राणि यक्षक्तांस्ते पितुपिता जहान स्वर्गदः राजन्यः इन्द्र प्रियङ्करः विप्रजितः सिंहकायाम सिंहिकायां सदं चैकम् आजिजनत् आहो ज्येष्ठं खेद सदं गृहत्वं च गृहत्वं जय उभागतः अतात सुगतं वंशो यो आदित्यर अनुभूर्वसः यत्र नारायण देवः स्वांसेन अवतरत् विवस्मान् आद्यमा उषा त्वष्टात् सविता भगः ताता पिता वरुणो मित्रः सक्र स्वतः शात्रदेवं संख्यासूयद वै वेदनं च महाभाग यमं देवं यमिं तदा सैव भूत्वाद बलवः बलावत्सास्त्यो सुशिवे भुविः छाया शनिचरम देवः सावर्णं च पुणुं ततः कन्यां च तावतिम जया वै पवरे संवरणम पतिम अर्यं न मातृका पत्निः तयोश्चश्रनयः सुतः अत्र वै मानुषी जातिर् ब्रह्मण चोपगद् भूषाणपत्यः पृष्ठात् अक्षदन्तो अपवत् पुरः यो असव रक्षाय कुपितम यः स विवृत्तवृत्तजः प्रस्तुत इत्यानुजा भद्रा रचना नाम खंडका सन्निवेशयोर्जक्तिः विश्वरूपश्च विद्यमान तमवृज सरकणः स्वश्रियमर्थसदाम् अभि विमदेन परित्यक्ता पूर्ण आंगिरसेन यत् अधशब्दमध्यायः राजवाच कास्य हेतुः परित्यक्ता आचार्येण आत्मनः सदाः एतत्क्षिप्त भगवान शिष्याणाम् अक्रमं गुरौ शिशुवाच इंद्रस्त्री भुवनैश्वर्य मधुर्लंघित सत्पदः मरुद्भिर्वसुभिः ऋतैरादित्यैर्नृभिर्नृपः विश्वदेवश्च खात्यश्च नासत्याप्यं परिष्ठितः सिद्धचारणगन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधर अप्सरोभिश्च केन्द्रैः पदगौरगैः निषेव्यमाणो भगवान् स्तूयमानश्च भारतः उपगीयमानः ललित आस्थान अत्यासनाश्रितः पाण्डुरेण आदपत्रेण चन्द्रमण्डलचारुणः व्यक्ताचार्यः पारमेश्चामरव्यजनादिभिः विराजमान भौलम्यः सकतासनया वृषम स यदा परमाचार्यं देवानाम् आत्मनश्च नाप्यानन्दत सम्प्राप्तं प्रतिदानासनादिभिः वाचस्पतिं मुनिवरं सुरासुरं नमस्कृतं न चचालासनादिन्द्र पश्यन्नपि सभागतं तदा निर्गत्य सहसा कविरांगिरस प्रभुः आयु स्वगृहं दृष्टमे विद्वान् श्रीमद विक्रियाम तर्ह्यव प्रतिबुद्ध्येन्द्रो ऊर्हेरणम् आत्मनः गर्हयामास सदसि स्वयम् आत्मना अहो पद मम असाधु कृतं वै अप्रबुद्धिना यन्मयैश्वर्यमत्यनः गुरुः सदसि हास्पदः को दृश्यते को कृत्यत् पंडितलक्ष्मीमन्त्री विष्णव पदेरपि अयहमासुरम भावम् एतात्य विभूतेश्वरः ये पारमेष्ठ्यम दर्शनम् अधितिष्ठन् न कञ्चन प्रत्युत्तिष्ठेति ब्रूयो धर्मं तेन परं पितुः देशम् कुमुददेष्टॄणां पदं तमसिख्यतः ये शतत्युर्वशस्ते वै मज्जन्त्यस्मप्लवा इव अदहम् अमराचार्यम् आघातदर्शनम् त्वजम् प्रसादयस्य निषदः शेषणा तच्चरणं स्पृशन् एवं चिन्तयतस्तस्य मोहनः भगवान् गृहात् बृहस्पतिर्गदा अदुष्टं कदिमत्यात्ममायया गुरुर्नादिगतः सख्यां परीक्षन् भगवान् स्वराट् ध्यायन् दियः सुरयुक्तः सर्वनालपदात्मनः तच्छ्रुत्वैवासुराः सर्वे आश्रित्यौसनसं मदम् देवं प्रत्युत्यमं चक्र दुर्मदा आदतायनः दैर्वशिष्टेषु दीक्ष्णैः निर्भिन्नाङ्गोरो बाहवः ब्रह्माणं शरणं जग्मुः सहेन्द्रः नदकन्तराः तांस्तथाप्यर्थितान् वीक्ष्य भगवान् आत्मपूर्वजः
कृपया पर्यादेव उवाच परिशान्तयन् ब्रह्मोवाच अहो पद सरश्रेष्ठह्यपत्रं वा कृतं महत् ब्रह्मिष्टं ब्राह्मणं तान्दम ऐश्वर्यान् नाम नाप्यनन्दत तस्यायम् अनयस्यासीत् स्वरेभ्यः पराभवः प्रक्षिणे प्रक्षिणेभ्यः स्वैरिभ्य समृत्तानं च यत् पसुरः अगमनत्वशत पश्य प्रक्षिणानुगुर्वादिक्रमात् सम्प्रत्युपदिशितान् वयः काव्यमाराध्य भक्तितः आदतः आदिधीरन् गणयनम ममाभिः भृग देवतः त्रिविष्टभम किं गणयन्त्यवेत्यं गणयन्त्यवेत्यं मन्त्र भृगुणाम् अणुशिक्षितार्थः न विप्रगोविन्दं कविस्मरणम भवन्त्यवत्राणि नरस्मरणम तात्मस्वरूपं भजतासु विप्रम तदस्विनम ताष्टमादात्मपन्तं सभाजितात्तन स विदास्यते बहु यदि शमिष्यत्वम् उदास्य कर्म शेषुवाच स एवं उदिता राजन् ब्रह्मणः भगतस्वरः त्रिशमित्वाष्टमुपव्रज परिष्वजेदमब्रुवन् अब्रुवन् देवोऽथ वयं ते अदितयः प्राप्त आश्रमं पत्रमस्तु ते काम संपत्त्यतां तावत् पितॄणां समयोजितः पुत्राणां हि परोधर्मः पितृशुश्रूषणां समयोजितः पुत्राणां हि परोधर्मः पितृशुश्रूषणं सदाम अभिपुत्रपदां ब्रह्मण किमुत ब्रह्मचारणम् आचार्यो ब्रह्मणो मूर्तिः प्रजामूर्ति हि प्रजापतेः प्रातः मरुत्पतिर्भूमिर्माता साक्षात् प्रक्षिते सनुः दययः भगिनी भूमिर्धर्मस्य आत्मा अदितिः स्वयं अग्निरप्यागतो मूर्तेः सर्वभूतानि चात्मनः तस्मात् पितॄणाम् आर्तानाम् आर्तिं परपरापमं दवसापणयस्ताद संदेशं कर्तुमर्हसि ऋणीमहे तु उपाध्यायं ब्रह्मेष्टं ब्राह्मणं कुर्म यदाञ्जसा विशेष्यामः सपत्नंस्तव तेजसा न गर्हयन्ति ह्यत्तेषु यविष्टाङ्ग्रि अभिवादनं छन्दप्यन्यत्र न ब्रह्मण भयो ज्येष्ठस्य कारणं ऋषिर्वाच अप्यतितः सर्गणैः पौरोहित्ये महातपः स विश्वरूपास्थानः प्रसन्न लक्ष्मया गिरा ऋषिर्वाच विगर्हितं धर्मशीलैर्ब्रह्मवच्च उपव्ययं कथं न मत्कृतो नाथः लोकेशैर अभियाचितं प्रत्यक्यास्यति तशिष्य स एव स्वार्थ उच्यते रागेचरणं हि तनं हिंसुलाञ्छनं ध्येनः निर्वर्तित साधु सत्कृह्य कथं विगर्ह्यं न कथं यादीश्वराः पौरोदशं हृष्यति येन दुर्पतिः तदा भिन्न प्रतिब्रूयाम गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणिरर्थश्च साधु ये श्रीशुवाच तेभ्य एवं प्रतिश्रुत्य विश्वरूप महातपः पौरोहित्यं वृद्धचक्रे परमेण समाधिनः येषरत्विषम श्रियं गुप्तम् औसनस्यापि विद्यः आचित्यतान् महेन्द्राय वैष्णव्या विद्यया विभो यया गुप्तमः साक्षाज्जिज्ञ असुर चमुर्विभुः तां रहस्य महेन्द्राय विश्वरूप उदारधिः श्री हरिनमः गोपिकार्जुन गोविंद गोविंद। अदाष्टमध्यायः राजवाच यया गुप्त साक्षात् ऋभुसैनिकान् क्रीडन्निपविडचित्तैलोक्या बभुजे श्रियं भगवन्स्थानं ममाख्या हि वर्मनारायणात्मकं यदा आदतायनः शत्रुनियनः गुप्त अजयन् मृते श्रीशुवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्राय अनुपृच्छ्यते नारायणाख्यं वर्मः तद्इहैकमना शृणु। ऋषिर्वाच दौताङ्ग्रि पाणिराचार्य स पवित्र उदमुखः यदस्वाङ्गकरन्यासो मन्त्राप्यं वाक्यतः शुचिः नारायणमयम वर्मः सन्नह्यत् वय आगते पादयुर्जानुर्वोरुर्वोरुर्वोरुतरे हृत्यदोरसि मुखे सरस्य अणुपूर्व्या ओङ्कारादीनि विन्यसत् ओं नमो नारायणायेति विपर्ययम् अदापिपा अरण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादि यहारान्तम् अंगुष्ठपर्वसु प्रणवादि यहारान्तम् अंगुल्य अंगुष्ठपर्वसु न्यसेत् तृतीय ओंकारम विहारमणुवर्तने षकारं तु भ्रुवोर्मध्ये नकारम शिखया दिशेत्। ओंकारम विहारमणुवर्तने
निषेध तृतीय ओंकारम विकारमण मूर्तनि शकारम तो ब्रुवर मध्य नकारम शिकया दिशेत वेकारम नेत्रयोर व्यंजन नकारम सर्प संदेशो आहारम अस्त्रमुद्देश्य मंत्रमूर्ति भवेत बुधः सवे सर्गम पठन्तं तत् सर्वदिक्षु विनिर्दिशेत् ओम विष्णवे नमः इति आत्मानं परमं ध्यायति ध्येयं षट्शक्तिभिर्युतं विद्या जयस्तवो मुक्तिं यमं मंत्रमुदाहरेत् ओम हरिर्विदत्यान् मम सर्परक्षां न्यस्ताङ्घ्रिपद्मः पदकेन्द्रपृष्ठे हरारि चर्मासि कदेश स्थाप पाषाण तदानो अष्टगुणाष्टबाहुको जलेश मां रक्षतमूर्तिः यादव गणेभ्यो वर्णस्य पाशात् स्थलेश माया बडुपामणाभ्यात् त्रिविक्रमके अवधु विश्वरूपः उदृष्टस्फटव्याजी मुखादिषु प्रभुः आयन् नृसिंहो असुरयोधपारिः विमुञ्चतैक्यस्य महाट्टहासं दिशो विनोदन्यपदंश्च गर्भः रक्षत्वसवमात्मनि यज्ञकल्पः स्वतं श्रियोन्नीतमतरो वराहः रामात्रिकोटेश्वर विप्रवासे सलक्ष्मणाभ्यात् वरदाकृज अंशुमान् मामुकधर्मात्तखिलात् रमादान् नारायणपादो नरस्य हासात् ततस्तयोगात् योगनाथपायात् उनेश कपिल कर्मपन्थात् सनत्कुमार अवधू कामदेवात् हयशेष मां पदि देवहरणात् देवशिवजः पुरुषाच्चनान्तरात् कुर्म हरिर्मां नरयात् अशेषात् धन्वन्तरि भगवान् पार्थपत्यात् द्वन्द्वात् भयात् ऋषभो निर्जितात्मा भयात् ऋषभो निर्जितात्मा यक्षलोकात् अवदात् जनान्दात् बलो गणात् क्रोधवशात् अहीन्द्रः त्वयिवायिना भगवान् अप्रबोधात् बुद्धस्तु भाखण्ड गणात् प्रमादात् कल्कि कलिः कालमलात् प्रभादु धर्मवनायोरो गृदावतारः मां केशव कथया प्रादरभ्यात् गोविन्द संगमम् आत्मवेणुः नारायण प्रार्थन उदात्त शक्तिः मध्यन्दिने विष्णु अधीन्द्रपाणिः देवो अपराह्ने मधुहो कृतन्वा सायं त्रिधामावद् माधवो मां दोष ऋषिकेश उदात्तरात्तः निशित योग अवधु पद्मनाभः श्रीवत्सधाम अपररात्रीशः प्रत्योष ईशः आसिधरो जनातनः दामोदराव्यात् अनुसन्त्यम प्रबाधे विश्वेश्वर भगवान् कालमूर्तिः चक्रं जिघान्तानल दिक्मनेमि प्रमण समन्तात् भगवत् प्रयुक्तम तन्दक्ति हरिसैन्यमासु कक्षं यदः वादसगो हुताशः गदे असनिस्पर्शनं विस्फुलिङ्गे निष्पिण्डि अजित प्रियासि कुष्मण्ड वैनायक यक्ष रक्षो बोधग्रहं चूर्णयार्यन् तं यादतान प्रमद प्रेदमात्र यशाच विप्रग्रह घोर दृष्टिन् नरेन्द्र वित्रापय कृष्ण बोरिदो हेमस्वनः हरेर्हृदयानि कंपयन् तम दिक्मदारासि हरारि सैन्यं येष प्रयुक्त मम चिन्ते चक्षुंसि चन्द्र चादय त्वषामहोनां हरपापचक्षुराम यन्नो भयमकर्हेभ्य अभूत् केदुभ्य नृभ्य एव च सरिसुभेभ्य दंशेभ्य भूतेभ्यो अहोभ्य एव वा सर्वान् एतानि भगवन् नामरूपास्त्रकीर्तनात् पर्यान्त संशयं सत्य येन हर्षय प्रदीपकः गरुड भगवान् स्तोत्रस्तोभश्चन्दोमय प्रभुः नक्षत्रशेषकृच्छभ्यः विश्वक्सेन स्पनापभिः सर्व आवुत्भ्यो हरे नाम रूपायान् आयुधानि नः बुद्धिन्द्रियमण प्राणन् पान्तु पार्षदभूषणः यदा हि भगवान् एव वस्तुतः सतसच्चयत् सत्येन अनेन न सर्वे यान्ति नाशमुपात् उपद्रवः यदैकात्म्याम् अनुभावानां विकल्परहित स्वयं भूषणायुधं लिङ्गाख्या तत् शक्तिस्पमायः तेनैव सत्यमानः तदुपक्त्या भगवान् हरिः पाद सर्वैः स्वरूपेणः सदा सर्वत्र सर्वगः यदिक्षुत्वमद समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रजाभयं लोकभयशनेन स्वतेजसा ग्रस्त समस्ततेजः भगवन्निदमाख्यातम् स्मर्म नारायणात्मकं विजयस्यञ्चसा येन सदंसितो असुरयोतपान् एतद्धारयमाणस्तु यं पश्यति चक्षुषा पदा वा संसृजत् सत्यः सात्वसात् स विमुच्यते न कुतचित् भयं तस्य विद्यां वदारयतो भवेत् राजतस्योक्रादिप्यो यक्रादिप्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् त्वजः योगधारणिका स्वाङ्क्रम जहोस कुमर्दन्वनि तस्योपरि विमानः कन्दर्पपतिरेकतः यौ चित्रदः श्रीपरिपदहो यत्र त्वजक्षयः पकणान्यपदत् सत्यः स विमानश्लभाक्षरः स बालगिल्यवचनात् अस्तिन्यादाय वचनात् अस्तिन्यादाय विस्मृतः प्राच्य प्राचीं सरस्वत्यां स्नात्वा धाम
स्वमन भगाते शिशुवाच यदम शुणुयात् कालो काले यो धारयते चातुरतः तम नमस्यन्ते बोधाने मुच्यते सर्वतो पयात् यदम विद्याम् अधिगतो यशोरूपचतक्रतुः त्रैलोक्य लक्ष्मी बुभुजहे विनिर्जित्य मृदे असुरान् श्रीहरे नमः शमशमि नमः गोपिकार्जुन स्मरण गोविंद गोविंद அதுதான் தகுதி இல்லாதவங்களுக்கு உபதேசம் பண்ணக்கூடாது. இந்திரனுக்கு உபதேசம் இப்போ இந்திரனே பார் குரு வதம் மாற்றம் ஆரம்பிக்கிறான். இந்த அத்தியாயத்தில் பார்த்தா இந்த 9வது அத்தியாயத்தில் பார்த்தா ஓம் நமோ அது நவம அத்தியாய श्रीवाच दास्यासन विश्वरूपस्य श्रीराम चित्रेणि भारतः सोमवेदं सरावेदम् अन्नादविधि सृष्टम सवै प्रकृष्यते व्यक्तो मागम प्रत्यक्षमुच्चकैः अवदत्त यस्कवितरहो देवः स प्रश्रयं त्रिवः स एव हि ततो भागं परोक्षम् असुरान् प्रति यजमान अवहत् भागं मातृस्नेहवशानिकः तत् देवहरणं तस्य धर्मालिकं सुरेश्वरः आलक्ष्य तथा वेदस तच्चेषान् याचिनत् वृषा सोमवेदं तु यत् तस्य कलविंग सरावेदम अन्नादम यत् दित्रिः ब्रह्महत्यम अंजलिना चक्रः यतभीश्वरः संवत्सरान्ते तदगम बोधनं स विसुत्तये भूमि अम्बुत्रमयोषित्यश्चतुर्था यवदत् हरिः भूमिस्तरीयं चक्रः गादपूर्वरेण वै हिरणं ब्रह्महत्यायाः रूपं तपोमं प्रदर्श्यते दुर्यं चेद विरोहेण वरेण चक्रुतमः देशं निर्यासरूपेण ब्रह्महत्या प्रदर्श्यते सत्तत्काम वरेणाहं तुरीयं चक्रुः स्त्रियः अजोरूपेण तास्पम्भो मासे मासे प्रदर्श्यते रव्यभूय वरेणावस्तुरीयं जक्रुर्मलम तासुत्पत्तिपेणाप्यं नष्टं तत्तरदि शिवन आदपुत्र सदस्त्वष्टा जुहावेन्द्राय शत्रभिः इन्द्रशत्रुविवतस्व माचिरं जहि वित्वशम अदान्वाहार्य पच वचनात्तुत्थितो घोरदर्शनः आदान्वाहार्य पचनात् उत्थितो घोरदर्शनः कृतान्त इव दुरोहणम युगान्त समये यदा विश्ववर्तमानम येषु मात्रम दिने दिने रक्तशैल प्रदीकासम संध्या प्राणिक वचसम तप्त ताम्रशिखा स्पर्शम मध्याह्नाक्रोक्र लोचनम देदीप्यमाणे त्रिशिखे 16 आरभ्य रोदसी तत्यन्तम उन्नतन्तम च चालयन्तम तत्पदा महिम तरी गंभीर वक्रण पिपदा च नभस्थलम लिखता जिह्वयक्षाणि प्रसता भुवनत्रयम महदः रौतदृशनांशेन जम्बमाणं मुहुर्मुहुः वेत्रस्तातोतवर्लोका वीक्ष्य सर्वे दिशो दश येनावृतो इमे लोहस तमसः त्वाष्ट्रमूर्तिना सविवृत्त यदि प्रक्तः पावः परमतारणः तं निजक्तुरभित्रत्यः सगणः विबुदर्शभः स्वैषैः दिव्यास्त्र शस्त्रौकिः स्वाकृष्यते तानि कृष्णसः तदस्ते विस्मितः सर्वे विषण्णः दर्शते सः प्रत्यञ्चम् आदिपुरुषम् अवदस्तुः समाहितः देववचो वायुअम्बरान् अग्न्य क्षिदं यस्त्रिलोकः वायु अम्बराग्नि अप्षिद यस्त्रिलोकः ब्रह्मादयो वयम् उत्पचन्तः हराम यस्महि बलिम् अन्तो असौ विवेदि यस्मादर्णम ततो नः अभिस्वदन्तं परिपूर्ण काम स्वेनैव लाभेन समं प्रशान्तं विनोब सल्पत्यपरं हि बालिशः स्वलाङ्कुलेनादि तितत्ति सिन्तुम यशोरसंख्य जगतिम स्वनाभम मनोज्ञता आपत्य तदार दुर्गम स एव नस्त्वाष्टं भयात् तादा आश्रितान् वारिश्चरो अभिनूनम पुरा स्वयंपुरभि संयमाम्ब युतिर्नवादोर्मिरविः खलाखराले एव अरविन्दात् परिदस्तरा तदारः तस्मात् भयात् येन स नो अस्तु पारः एक ईशो जजमायुजातः ससर्ज येनान् सुजाम विश्वम् अयं न यास्यामि
पुनः समीहतः पश्यामि लिङ्गम प्रदिकेशमानिनः योनः सपत्तन प्रसम आत्यमानान्त दैवस्य दिजङ्गन्तसु नित्ययेवः कृतापदारस्तनभिः स्वमायः कृत्वा आत्मसात्पादियुगे युगे च तमेव देवं वयमात्मदेवदम परं प्रधानं पुरुषं विश्वमन्यत् प्रजाम सर्वे शरणं शरणं स्वर्णं सनो दास्यसिद्धि दास्यति सं महात्मा शिशुवाच यदि तेषां महाराजः शरणम् उपदिष्टताम् प्रदर्श्य दृश्यभूताभिः सङ्गचक्रकदातरः आत्मतुल्यः षोडशभिर्विना श्रीवत्सकौस्तुभः पर्युपासितम् उन्नित्र शरदम्बुरुहेक्षणम् दृष्ट्वातम् आवणौ दृष्ट्वातमवणवो सर्वैः शिक्षाणाह्लाद विक्लवाः शिक्षाणाह्लाद विक्लवाः ताण्डवत्तपैदः लाचनचनिर्वुत्थाय दृष्टभो देववचः नमस्ते यज्ञवेद्याय वयसे युवदयिते नमः नमस्ते हस्तचक्राय नमः सुपुरुहोदये सुपुरुहोदये यद्देह गदिनाम दृष्टनाम ईशिदो परमं पदम नार्वाचेनः विसर्गस्य दादर्वेदितमर्हति दादर्वेदितमर्हति ओम नमस्ते अस्तु भगवान नारायण वासुदेव आदिपुरुष महापुरुष महानुभाव परम मंगल परम कल्याण परम कारुणिक केवल जगदाधार लोकैकनाथ सर्वेश्वर लक्ष्मीनाथ परमहंस परिप्रचकैः परमेण आत्मयोग समाधिना परिभावित परिस्फुरणं पारम हंस्य धर्मेणोत्गाडित तम कवाडद्वारे चित्ते अभवृतम् आत्मलोके स्वयं उपलब्धा निज सुखानुभवो भवान् द्रवबोधयित द्रवबोध इव दवायम विहार योगो यत् अशरणो अशरीर इदम् अनपेक्षित अस्मत् समवायम् आत्मनैव अभिक्रियमाणेन सगुणम् अगुण स्वजसि पासि हरसि अदत्र भवान् किं देवदत्तपत्तिः गुणविसर्ग पतितः पारतन्त्र्येण स्वगत कुशलम फलमुपाददात्याहोस्वित् आत्मा राम उपशमशेरः समञ्जस दर्शन उदास्त इति आपन विदामः न हि विरोध उभयम् भगवत् अपरिगणित गुणगणे ईश्वरे अणवगाह्य महात्म्य अर्वाचीन विकल्प वितर्क विचार प्रमाण आभास कुदर्क शास्त्र कलिल अंधकरणाश्रय द्रवक्राह वादिनाम विवदानावसरम् उपरद समस्त मायामये केवल एवात्म मायाम अंतर्ताय कोन्वर्तो दुर्गणैव भवति स्वरूपत्वया भावात् सम विषम मदेनम मदमनुसरसि यतः रज्जुगण्ड सर्वादितियम संयमिः पुनः सर्ववस्तुनि वस्तुस्वरूपः सर्वेश्वरः सकल जगत् कारणबोधः सर्वप्रत्यगात्मत्वात् सर्वगुण आभासोपलक्षित एक एव पर्यवशेषितः अधः भावः तपः अहिममृत रस समुद्र विदुषः सकृतावलीतया स्वमनसि निष्यन्दमान अनवरतं सुखेन विस्मारित तुष्टश्रुत ऋषिय सुकल्य सापासः परम भागवत एकांतिनो भगवती सर्वभूत प्रिय सुहृदि सर्वात्मनि निद्रां निरन्तरं निर्वृत मनसः कथमुह वा एदे मधुमदन मधुमूलः स्वार्थ कुशल आत्मप्रिय सुहृदः साधवस्त्वच्चरण अंबुजानुसेवां विसर्जन्ते तन्न यत्र अणरेम संसार पर्यावर्तः त्रिभुवन आत्मभवन त्रिविक्रम त्रिनयन त्रिलोकं मनोहरानुभाव तपेभ्यः विभूतयोः त्यज धनुजादयाश्चापि तेषाम् अनुभवक्रम समयो अयमिति स्वात्ममायः स्वर्णरं मृगं मिश्रित जडचराकृतिभिर् यदा पराधम दण्डतरः तदत्र एवं येनमभिः भगवन् जहि त्वाष्टमदः यदि मन्यसे अस्माकं तावकानां तपः नतानम ततः ततामह तव चरणनलिन युगल ध्यानानुबन्ध हृदय निकटानाम स्वलिंग पौरेण आत्मसात्कृतानाम् अनुकम्बा अनुरञ्चित विशद रुचिर शिशिर स्मितावलोकेन विकलितं मधुरं मुखर सा अमृत कलया शान्तस्तापन अणुकार्हसि
समयदम अद भगवस्माभिर अखिल जगत उत्पत्ति स्थिति लय निमित्ताय अमान दिव्य माया विनोदस्य सकल जीव निकायानाम अंतर्हृदयेषु बहिरपि च ब्रह्म प्रत्यक्षात्म स्वरूपेण प्रधान रूपेण च यथा देश काल देह अवस्थान विशेषम तत् उपलम्बक तया अनुभवतः सर्व प्रत्यय साक्षिणः आकाश शरीरस्य साक्षात् परब्रह्मणः परमात्मनः क्रियाणि व अर्थ विशेष विज्ञापनीय स्यात् विस्फुलिंगादिभिर इव हिरण्यरेतसः आदि स्वयं तत् उपकल्पया अस्माकं भगवतः परमगुरोस्तव सदबल छायायां विविध वर्जन संसार परिश्रमोपशमनी उपश्रुताम वयम यत्कामेनो उपसादिताः अदो एषः जहित्वाष्टम प्रसन्तम भुवनत्रयम् अस्तानि येन कृष्ण अस्त्रान् युतानि च अस्त्रान् युतानि च हंसाय दखर निर्याय निरीक्षकाय कृष्णाय मृष्टयस्य निर्वक्रमाय सत्संग्रहाय भवपान्त जा समाप्ता वन्ते फलिष्ठ कथये हरिये नमस्ते शिशुवाच आदिमो राजन सादरम त्रिदशे हरिः स्वयं उपस्थानमाहन्य राहदान अभिनन्दितः शिवहोणस्य प्रीतो अहं व सर्वश्रेष्ठ मधुवस्थान विद्यया आत्मशरीरस्पतिः पुंसां भक्तिश्चैव यया विमयिः किं दराभं मयि प्रीतिः तदाभिः विबुधशवः मय्ये कान्तो मदिर् नान्यन्मत्तः वाञ्छति तत्त्ववित् न वेदः कृपयः विपुणः स आत्मनः गुणवस्तुतृक् अस्य तान्निच्छतो यच्चेत् यदि सो असौ तदावितः स्वयं निश्चय संविद्वान् भक्त्यज्ञाय कर्म हि राधिः रोहिणो अवत्यम वाञ्छतो हि विषक्तमः भगवन्ख्यातपत्रम्भोः तत्यञ्चम ऋषिसत्तमम विद्याव्रत सर्वसारम गात्रम याचितमाचिरम सवा अधिगतः तत्यङ्ग अस्लिप्यम ब्रह्म निष्कलम यत्वः अश्वशिरो नाम दयोर अमरदाम यदात् तत्यङ्ग अदर्पणस्तष्ट्रे वर्मा वेद्यम तन्मदात्मकम विस्वरूपाय यत् प्रादत्त त्वष्टाद्यत् त्वम् अदास्ततः यस्मभ्यां जाचितः अस्मभ्यां धर्मज्ञो अंगानि दास्यति ततस्तैर आयुधश्रेष्ठो विश्वकर्म विनिर्मितः यनः वृत्रशिरोः हर्ता मत्ते च उपब्रह्मितः तस्मिन् विनिहतिः योयमतेजः अस्त्रायुध सम्पदः भूयः प्राप्स्यते पत्रम्बो न हिंसन्ति च मत्परान् श्री हरे नमः श्री गोपिका स्मरण गोविंद गोविंद मत्परान् श्री हरि नमः श्री गोपिका स्मरण गोविंद गोविंद दशमोऽध्यायः श्रीवाच इन्द्रवैभवं समादिश्य भगवान् विश्वभावनः पश्यताम् अनिमिषे नाम तत्रैव तदे हरिः तत्रापि याचितो देवऋषिराद्रवणः महान् मोदमानः उवाच प्रहसन्निव भारतः विहितारकः यं न जालितः शारीरिणं संस्थायं यस्तापित्रोः दोत्सहश्चेदनापहः यजे विष्णुनाम जीवानाम् आत्मा पृष्ठैः स्थितः कवोत्सहेत तं तादम भिक्षमाणाय विष्णवे देवोछो किं तत् दस्यजं ब्रह्मण पुंसां भूतानुकम्पितां भवद्विधानं महतां पुण्यश्लोकेत्य कर्मणां मनः स्वात्मपरो लोको न वेद परसङ्कटं यदि वेद न याचेत नेति नाह नेतीश्वरः यदि वेद न याचेत नेति नाह यतीश्वरः ऋषिवाच धर्मं च श्रोतकामेन ऋषिवाच धर्मं बक्ष्योत्कामेन ये मे प्रत्युत हृतः एष वः प्रियमात्मानं तजन्तं संत्यजाम्यहम्
यो अत्रेण आत्मना नादा न धर्मं न यशक्पुमन एकेतः बोधतयः स्वच्छ स्थावरेरभिः यदावन्नाब्जयो धर्म पुण्यश्लोकैः उपासितः यः बोधशोकाश्रयाभ्याम् आत्मा स्वच्छति हृष्यति अहो दैन्यमहो कष्टमपारकिः क्षणभङ्गुरः यन्नवगुर्यात् अस्वार्तिर्मत्यः स्वक्त्यादि विग्रहेः शिशुवाच एवं कृतव्यवसितो तद्यङ्गादर्पणस्तनुम् परे भगवती ब्रह्मण्यात्मानं सन्नयज्जहो यदाक्षासु मनोबुद्धि तत्त्वदृक् तस्तवन्तनः आस्तुतः परमं योगं न देहम् उपदे कदम आद्यन्तः वज्रमत्यम्य निर्मलः स्वकर्मणः मुने सुक्तिभिरुत्सुक्तः भगवद्तेजसान्वितः ततो देवगणैः सर्वे गजेन्द्रोपजसोपत सर्वैर्गजेन्द्रोपजसोपत स्तूयमानो मुनिगणस्य त्रैलोक्यं हर्षयन्निव तत्रमप्यत्र चेत्तम् असुराणीकयोतभिः चेत्तमसुराणीकयोतभिः पर्यस्तमोजसा राजन्कृतः रुद्रयवान्तकम् तदसुरणमसुरः रणः परमदारुणः त्रयदामुखे नर्मदायाम् अभवत् प्रथमे युगे रुद्रवसुभिः आदित्यैः अस्मभ्यां पितृपक्ष्मिभिः मरुद्भिः सात्यैः विश्वे देवैः मरुत्पदीं दृष्ट्वावत्यतरं सक्रम रोचमानं स्वया नामृष्यन्नासुरा राजनमृधे वृत्तपुरस्सरः नमुचे सम्बरहणवामत्यमतः ऋषभ अम्बरः हयग्रीव शङ्कुशिला विप्रसिद्धिरयोमुखः पुलामा वृषपर्वच प्रहेदिर् उत्कलः तैतयदलः यक्षरक्षंसिच मसरसः सुमालिमालि प्रमुखः कातस्पर परिच्छदः प्रदिशित्येन्द्र सेनाक्रम मृत्युरवि दुरासतम् अप्यर्थयन् असम्प्रान्तः सिंहनादेन दुर्मदः कदाभिः परिगैर्बाणैः रासमुद्गरदोमरैः सोलः प्रदस्वरैः गर्गैः शतग्निभिर्भूषुण्डिभिः सर्वतो अभागिरन् शस्त्रराष्ट्रैश्च विबुधशपान् नदे अदृश्यन्त सञ्चदः सरचालैः समन्ततः पुङ्गानुपुङ्गापतिते ज्योतिंशिव नवो गणैः नदे शस्त्रास्त्रवर्षौका ह्यासेदुः सरसैनिकान् चिन्नः चित्तपदैः देवीर्लघुहस्तैः सकर्षता आदर्शिनास्त्रशस्त्रौका गिरिशृङ्गतृमोपलैः अभ्यवर्षन् सरबलं चिर्चतुस्तांश्च पूर्ववत् तान् अक्षतान् स्वस्तिमदः विसाम्य शस्त्रास्त्रपूगैश्च शस्त्रास्त्रपूगैराद रत्नादः त्रिमिर्दशद्भिः विविधात्रिशृङ्गैः अवीक्षतांस्तत्र सुरीन्द्र सैनिकान् सर्वे प्रयासा अभवन् विमोकः कथः ते गणेश दैत्यैः यदानुकूलेषु यतः महत्सु क्षत्रैः प्रयुक्त ऋषधि वृक्षवाचः देह सप्रयासं विदतम निरीक्षः हरावभक्त आदयुक्तदल्पाः पलायनायाजमुखे यशः पदं मनस्ते तदुरात्तसाराः तत्र आश्रांस्तान् अणुगान् मनसे पदप्रेक्ष पपाश एतत् प्रलायितं प्रेक्ष फलं च भग्नम् वयने तीव्रेण निपहास्य वीरः कालोपपन्नम् विचरम मनस्विनां उवाच वाचं पुरुषप्रवीरः हे विप्रसिद्धे नमुचे पुलमन् मया नल्पच्चम्बर मे शृणुत्वम् यादस्य मृत्युर्वयेश सर्वतः प्रतिक्रिया यस्य न चेह कृप्ता लोकयशश्चात् तदो यदि क्षमं को नाम मृत्युं न गृणीत युक्तं तौ सम्मदाभिः मृत्यु दौराभो यत् ब्रह्म संतारणया जितासुः कले बलम योगरदो विजह्यात् यदक्रनिर्वीरयेशये अनिवृत्तः श्रीहरिनम शमशमः गोपिकार्जुन स्मरण गोविंद गोविंद। अदेकादशोऽध्यायः श्रीशुकोवाच देयेवं संसतो धर्मं वशः प्रत्युराशेतसः नैवाग्रह्णन् वयत्रस्तः पलायन फलाद्भः विसर्ज्यमाणं प्रदन्नम् आसुरीम् असुरशवम् कालानुकूले स्त्रीदशः काल्यमानाम् अनादवत् दृष्ट्वादप्यते संकृतः इन्द्रशत्रुरमर्षितः तान् निवार्योजसा राजनिर्वस्येदम् उवाचः किं च उच्चरितैर्मातुर्
तावत्प्यः पृष्ठतो हरिः तहि पीतवतः श्लाघ्यो न स्वर्गः स्वरमाणि नाम यदि वः प्रदने शक्तः सारम्भः शुल्लकः यशति ओकदृष्टमात्रमेन चेत् राम्यसुखे स्पृहा एवं सर्वगणान् पुरतो पेशकेन वपुषा गिरिपुण्य प्रणदत्ते सुमहाप्राणो येन लोकविच्छेदसः युधेनः देवगणः सर्वे वृत्रविस्फोटनेन वै निवेदनोच्यतः भूमौ यदि वासनिना ह्यदाः अमर्तपत्यं सरसैन्यमातरं निमीलिताक्षमं रणरङ्ग दुर्मतः कां कम्बयन् उद्यतासूल ओजसा नालं वनमयूतपतिर्यदोन्मदः विलोक्यतं वज्रधर अत्यमर्षितः स्वशत्रवे अपित्रवदे महागतां शिक्षवताम् आवदति मे सुदुत्साहं जक्राह पामेन हरेण लीलया स इन्द्रशत्रुः कुविदः प्रशंतयः महेन्द्रवाहं कदयो कृपक्रमः जघानुकम्बस्थलवोन्नतन् मृदः तत्कर्म सर्वे समपूजयन् नृप ऐरावदो वृत्त कदापि मृष्टो कुगृतो अत्रिः कुलिसाहदो यत अवासरत् प्रियन्नमकः सहेन्द्रो मुञ्चन् असृक् शब्दधनुर्भृशात्तः न सन्नवाहाय विषन्न चेतसे प्रायुङ्क्त वयसद् गतं महात्मा इंद्र अमृतस्यन्ति कराविमर्श विदक्षत बाहो अवदस्ते सदं नृपेन्द्राः खाम्यया एवं वज्रायुधं प्रातर्हणं विलोक्य स्वरं च तत्कर्म रसं समामहः स्वकेन वकेन हसञ्जगाद तत्र उवाच दृष्ट्या पवन मे समावस्थितो रिवर्यो ब्रह्मः गुरुः भ्रातृः च दृष्ट्यान्तरणो अत्याहम् असत्तमा युक्तयः मच्चोल निर्भिन्न त्रिशत् तथाचिरात् यो न अकृजस्यात्मविदो त्यजादिर्गुरोर् अपावस्किच दीक्षितस्य सम्यगर्गणः शरं स्यापृच्छत् पशुरिवाकर्ण स्वर्गकामः श्री तया कीर्तिर्विरोचितं त्वां स्वकर्मणः पुरुषादिश्च गर्ह्यं वृक्षणः मच्चोल विभिन्न देहम् अस्पष्टपत्नी वह्निं समदन्ति कृतः अन्यनु ये द्वेह रसं समज्ञा ये ह्युच्यतास्त्रा प्रहरन्ति मह्यं नैर्बोधनाथान् सकलान् निषादः त्रिशूल निर्भिन्न गलिर्यजामि अदो हरिमेः कुलिसेन दीर्घहर्ता प्रमत्यैव शिरो यदिह तत्रान्तृणो भूतबलिमे विदायः मणस्विनम पातरज प्रकृत्स्ये सुरेश कस्मान्न हिनोषीत् वज्रमः पुरस्थितः वैरिणि मध्यमोघं मा संशयिष्टा न वदेव वज्रं स्यान् निष्फलं कृपणार्तेव ज्ञाञ्च अन्वेष वज्रस्तपः सक्रियतेजसा हरे तदिच्छेस्तपसा च द्यजितः तेनैव सत्यं जहि प्रश्नयन्त्रितो यदो हरिर्विजया श्रीगुणास्ततः अहं समादाय मनहो यदा आह संकर्षण तच्चरणारविन्दे तद्वज्रसंहोल्लुलितक्राम्य भासो पदिं मुनिर्याम्यापवित्तलोगः पंसमकलैकान्तधियां स्वगणम या सम्पदः दिवि भूमौ असायाम नराधियत्त्वेष उद्वेग आदिर्मदः कलिर्व्यसनं सम्प्रयासः त्रैवर्गिकायास विघातमस्मत् पदिर्विदत्ते पुरुषस्य सक्र तदो अनुमेयः भगवत् प्रसादः यो दुर्लभो आकिञ्चन गोचरो अन्यैः अहं हरे तव पादैकमूलदासानुदासो बपितास्मि भूयः मनस्मरेता सुपतिर्गुणंस्ते गृह्णात् वा कर्म करोति कायः न नागपृष्ठं न च पारमेष्ट्यं न सार्वभौमो न रसाधिपत्यं न योगसिद्धिरबुणर्पमुं वा समञ्च सत्त्वपरह्ये काङ्क्षे अजातपक्षाय मातरं ककः सन्न्यं यदा वत्सधराक्षुदात्तः प्रियं प्रिये प्रविशितं विषन्न मनो अरविन्दाक्ष तदुक्षते त्वं ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकल्पभिः तन्मायया आत्मात्मज तारकेषु आसक्तचित्तस्य न नादभूयात् श्रीहरे नमः शरणं गोपिका गोविन्द गोविन्द अदत्वादशद्यः ऋषिर्वाच एवं जिहासुन्द्रवः देहमाजं नृत्यं बलं विजयानं मन्यमाणः सोलम प्रगृह्याप्यपदत् सुरेन्द्रम यदा महापुरुषं कैडभ स्वाप्सुः तदहो विकान्ताग्नि कडोलजिह्वमावित्य सोलम तरसा सुरेन्द्र चित्त महेन्द्राय विनत्य वीरहो हदो आसिः पापेदि रुषा जगाद अपदत्त तत् विचलत् उल्कवत् निरीक्ष्य दुष्प्रेक्ष्यम् अजाद विक्लवः वज्रण वज्रैः सलपर्पणाच्छिनत् भुजं च तस्योरे
तस्योरघराज भोगम चिन्नैक बाहु परिगण पुत्र संरप्ता सत्य गृहीत वज्रम हनु तदा तदा डेन्टमदाम वरेवम वज्रम से हस्तन न्यपतन महोन तस्य कर्मादि महात्पदम तत् सुरासुरश्चारण सित्त संकाः अभोजम सत्व पुरुहोद संकटम निरीक्षः हेदि विशुक्रशोर्वृषम इंद्रण वज्रम जगृहे विलज्जितश्चिदम स्वहस्तात् हरिसन्निधौ पुनः तमः पुत्रहरः अतच वज्र जहिस्वशत्रं न विषादकालः योत्सतम कुत्र चिदादायिनां दय सदैक्षत्र न वै फलात्मनाम विनयकमुत्पत्ति लय स्थितिस्वरम सर्वज्ञ माध्यम पुरुषम सनातनम लोक सबला यस्यमे स्वसन्ति पुरुषा पशे तजायव शचः पत्तः सकाल इह कारणम ओजसः बलम प्राणम अमृतम मृत्युमेव च तम अज्ञाय जनः एतम् आत्मानं मन्यते जहरम यदा तारमये नारी यदा छन्द यन्त्रमयो मृगः एवं बोधाने मघवन्ने ईशतन्द्राणि वित्तिभोः पुरुषः प्रकृतिर्व्यक्तम् आत्मा बोधेन्द्रियाशयः सक्ष्णवन्त्यास्य सर्गादः निविरः यथानुग्रहात् अविद्वान्येवम् आत्मानं मन्यते अनिशम् ईश्वरम् बोधे सृजति बोधनः ग्रसते तानि वै तैः स्वयम् आयुषकीर्तिरैश्वर्यम् आशिषः पुरुषस्य भवन्त्येव हि तत्काले यदा नित्योर्विवर्ज्यः तस्मात् कीर्तिर्यशसो तस्मात् कीर्तिर्यशसो जया अपजय तस्मात् कीर्तिर्यशसो जया अपजयोरपि समस्यात् सुख दुःखाभ्यां वृत्ते जीवितयोस्तदा सत्त्वं रजस्तमेधिः प्रकृतेनात्मनो गुणः तत्र साक्षिणम् आत्मानं यो वेदं न सम्पद्यते यस्य मां विद्यजतं शक्र रत्नायुधभुजं मृदे गणमानं यथाशक्तिः तपः प्राणाज्जिहिषया प्राणक्लहो अयं समरैक्षक्षो वाहनासनः आतरणः ख्यायते अवश्यः जयो अमुष्य पराजयः श्रीवाच इन्द्रवृत्तवशः श्रुतः कदालीकम् अभुजयत् गृहीत वज्रः प्रहसंस्तमाह कदविस्मयः इन्द्रवाच अहो दानवसित्वासि यस्य ते मदिरितृषि भक्तः सर्वात्मनात्मानं सुहृदं जगति स्वरम् भवान् आदर्शिन् मायामवै वैष्णवेन जन्मोहिनीं यत् विहायासुरं भावं महापुरुषतं गतः कल्पितं महदाश्चर्यं यत्र प्रकृतिस्तवः वासुदेवे भगवति सत्त्वात्मनि दृढामधिः यस्य भक्तिर्भगवतिः हरो निश्चयस्वरे विक्रीडितः अमृताम्बवतौ किं श्रुतैः कादकोदकैः शिशुवाच इति प्रमाणो अन्योन्यं धर्मजिज्ञासया नृप योदाते महावीर्याद्वेन्द्रवृत्तौ इदाम्पति आवित्य परिकमृतः काष्णायासम् आदितमः इंद्राय प्राहिरत् गौरम वामहस्तेन मार्ष सदवृत्तस्य परिगम खलं च खरबो ममं चेच्यते गोवत् देवः वज्रणः सदपर्वणा तर्प्यमुत्कृत्यं मूलाप्यं बभुः रक्तस्रवो असरः छिन्नवक्षो यदा सुकोत्रः खात् पृष्ठो वज्रणा हतः कृत्वातरं हनुम बभुः दैत्यः दिव्यतरं हनुम अभो गम्भीरवक्त्रेण लेलिहोल्पणं जिह्वया तंष्टाभिः कालकल्पाभिर्ग्रसन्निव जगत्त्रयम् आदिमात्र महागाय आक्षिपं तरसा गिरिराड् पादचारिणिव पद्यं निर्जरयन् महिम चक्रस समासाद्य वज्रं सदः सहवाहनं महाप्राणो महावीर्यः महासर्प इव त्रिवम् वृत्रहस्तग्रस्तं तमालक्ष्य स प्रजापतिः सुरः कष्टमिति निर्विण्ण शत्रुचक्षुः कष्टमिति निर्विण्ण चुकृषुः समहर्षयः निगिर्न अप्यसुरेन्द्रेण न ममारोतरम गतः महापुरुष सन्नतो योगमाया बलेन च व्यत्वा वज्रेण सत्कुशम निष्क्रम्यः बलवित्त विभुः उच्चगर्तसरः सत्वगिरिशृङ्गं विभोजसा वज्रस तत्कन्दरम् आशुवेगः कन्दन् समन्तात् परिवर्तमानः न्यपातिकत् तावद् अहर्गणेन यो ज्योतिषामयेने पात्रहत्यै तदा चके तुन्दभयो विनयदुर्गन्धर्व सिद्धाः समहर्षि संघः पात्रक्नलिङ्गे तमभिष्टुवाण मन्दिरमुदा कुसुमैर् अप्यवर्षन् पुत्रस्य देहं निष्क्रान्तम् आत्मज्योतिररिन्तम पश्यतं सर्वलोकानाम् अलोकं समुपद्यते। श्रीमद्भागवते महापुराणे पारमहंस संहितायां
षष्ठस्कन्धे मित्रवधो नाम द्वादशाध्यायः। श्रीहरे नमः। शं शं नमः। गोपिका जीवनस्मरणं जीवस्मरणं जीवनस्मरणं गोविन्द गोविन्द। जय जगन्नाथ स्वामी जय जय राम राम। जय जगन्नाथ स्वामी जय जय राम राम। जय जगन्नाथ स्वामी जय जय राम राम। सीतापति राम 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 राम। श्री हरे नमः। श्री हरे नमः। श्री हरे नमः। गोपिका जीवन स्मरणं गोविंद गोविंद। வந்து ஸ்ரீமத் பாகவதத்தில் ஆறாஸ்கந்தத்தில் 13வது அத்தியாயம் பாராயணம் பண்ணலாம். அது त्रयोदश अध्यायः. श्रीशुकोवाच रुद्र हदे तयो लोका विनाका सक्रेण बोलित सबालस्य भवन सत्यः विज्वरा निर्वृतेन्द्रियाः देवश्री पितृबोधान् दैत्याः देवानः स्वयं परिचक्मः स्वदिष्ट्यानि ब्रह्मेशेन्द्रादयस्ततः राजवाच इन्द्रस्य अनिवृत्तेर्हेतुः शोधमिच्छामि भो मुने येनासन् सुखिनो देवः हरे दुःखम् उदा अभवत्। श्रीशुवाच वृत्रविक्रमसंविक्तः सर्वे देवाः सहर्षिभिः तत्पदाय अर्थयन् इन्द्रं नैषद्भेदो बृहत्पदात्। इन्द्रोवाच श्रीभूजलत्रुमेर्येणो विश्वरूपपदोद्भवम् यव्यक्तमनुगृह्णद्भिः वृत्रहत्यां क्व माज्भिहम्। श्रीशुवाच ऋषयस्तदुवागन्यः महेन्द्रं यदमब्रुवन् या देश्याम वर्तन्ते अयमेदेन मास्मवैः। अयमेदेन पुरुषं परमात्मानं ईश्वरं लक्ष्मणनारायणं देवं मोक्षस्य अभि जगत्पदात् ब्रह्मः पितृः गोकुलः मातृः आचार्यः अगवान् स्वादः पुल्गसुको वाभिः सुत्यरण् यस्य कीर्तनात् तमस्मवेदेन महामहेन सत्तान् विदो अस्माभिः अनुष्ठितेन आत्माभिः सब्रह्मः चराचरं त्वं न लिप्स्यसे किं कलनिग्रहेण। श्रीशुवाच एवं संचोदितो मरुत्वान् आहनत्रिपुं ब्रह्महत्या हते तस्मिन् आसुसाद वृषाकविं तयन्त्रः स्मा सहत्तापं निर्वृतिर्नाम उमाविशत्। हरिमन्तं वाच्यतां प्राप्तं सुखयन्त्यपि नो गुणाः तां ततश्च अनुतापन्तीं चाण्डालीमिव रोहिणीं चरयः वेपणाङ्गीं चरया वेपमाणाङ्गीं यक्ष्मकस्ताम् अश्रुपदां विहिर्य परिधान्य येषां तिष्ठति वाशिनीं मेणगन्त्या सुगन्तेन कुर्वतीं मार्गदूषणम् अभो गतो दश सर्वः सहस्राक्षो येषां पदे प्राहुदेशं दशं तरुणं प्रविष्टनृपमानसं स आवसत् पुष्करणाल तन्दून् अलप्तबोः यदि हाक्निदूतः वर्षाणि सहस्रम् अलक्षितो अन्धः स चिन्तयन् ब्रह्मपदात् विमोक्षं तावत् ऋणाकं लक्षः शशास इत्यादव योगबलानुभावः स सम्पदैश्वर्यं मदान्तबुद्धिः निदस्त्रचां गतिम् इन्द्रपत्न्याम् अदो गदो ब्रह्मगिरोपगुहोदः पदं बलध्यानं निवारिदाघः पावस्तु दिक्तेपदः अदोजास्तं नाप्यबोधविदं विष्णुपत्न्या सदं ब्रह्मर्षयो अप्यद्य हयमेदेन भारतः यदा वत् दीक्षयान् चक्रुः पुरुषाराधनेन इतः अध्यजमाने पुरुषे सर्वदेवं मयात्मनि अश्वमेधे महेन्द्रेण विदुतेः ब्रह्मवादिभिः सभिः त्वाष्टवधुः भूयानभि पावचयो नृपः एतस्तेनैव शून्यः निहारैव भानुना स वाजमेधेन यदोदितेन विधायमानेन मरीचिमिश्रैः दर्शवाद्यक्तं पुरुषं पुराणम् इन्द्रो महानास विदुतपापः। इदं महा आख्यानम् अशेषपापणां प्रक्षालनं तीर्थपदानि कीर्तनं भक्त्योच्छ्रयं भक्तजनानुवर्णनं महेन्द्रमोक्षं विजयं मरुत्वतः पडयुर् आख्यानम् इदं सदा बुधाः शृण्वन्त्यतो पर्वणि धन्यं यशस्यं निखिलाकमोचनं विपुञ्चयं स्वस्तेनं तथा आयुषं। श्री हरे नमः। शरण शरण गोपिका जीवन स्मरणं गोविंद गोविंद।
अथ चतुर्दशोऽध्यायः। परिषद्वाच रजस्तमः स्वभावस्य ब्रह्मणवृत्तस्य पाप्मणः नारायणे भगवतिः कथमासीत् दृढामतिः देवानां सत्त्वानां ऋषीणां च अमलात्मनां भक्तिर्मुकुन्दचरणे शरणे न प्रायेण उपजायते। रजोभिः समसङ्ख्यातः पार्थिवैरिह जन्तवः देशं केचन हन्ते श्रेयो वै मनुजादयः प्रायो मुमुक्षवस्तेषां केचनैव सुजोत्तमं मुमुक्षूणां सहस्रेषु कश्चन मुच्येत सिद्धति मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रसन्नात्मः कोटिष्वपि महामुने तत्रस्तु स कथं पापः सर्वलोकोपतापनः इत्थं दृढमतिः कृष्णः आसीत् संक्राम उल्पने अत्र नः संशयो भूयान्शोधम कौतूहलं प्रभो यः पौरुषेण समरेः सहस्राक्षम् अदोषयत् सुदुवाच परीक्षितादः सम्प्रश्नं भगवान् बातरायणिः असंय सत्ततानस्य प्रजनन्त्य वचो अब्रवीत्। श्रीशुकोवाच शृणुष्वापहिता राजन् इतिहासमिमं यदा श्रुतं त्वयिवायन मुखात् नारदात् देवलादपि आसीत् राजा सार्वभौमः सूरसेनेषु वै नृप क्षत्रकेतुरिख्यातः यस्यासीत् कामधुङ्मही तस्य भार्या सहस्राणि दशाभवन् सान्तानिकश्चापि रुभो न लेभे तासु सन्ततिं रुभोदार्य वयो जन्मः विद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैश्चिन्ता वन्द्यावदेरभूत् न तस्य सम्पदः सर्वः महेशः वामलोचनः सार्वभौमस्य भूश्चयम् अभवन् प्रीतिहेतवः तस्यैकता तु भवनमङ्गिरां भगवान् ऋषिः लोहान् अनुचरन् एतान् अभागच्छत् यदृच्छया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः तदादित्यम् उपासीतत् सुहासिनं समाहितः महर्षिस्तम उपासीनं प्रश्रया वणतं शिधं अधिपूज्य महाराज समापाश्येदम् अब्रवीत्। अंगिरा उवाच अभिधे अनामयं स्वस्ति प्रकृतीनां तदात्मनः यदा प्रकृतिविर्गुप्तः पुमान् राजापि शब्दभिः आत्मानं प्रकृतिस्वत्तः निधाय श्रेय आप्नुयात् राक्षसः ततः प्रकृतयोः नरदेवाहिदातयः आदितारः प्रजामात्याः भृत्याः सैन्याद मन्त्रिणः पौरः जानपदः भूपः आत्मजा वशवर्तिनः यस्यात्मानुवशश्चेत् स्यात् सर्वे तद्वशगा इमे लोकाः सबला गच्छन्ति सर्वे बलिमतान्त्रिताः आत्मनः प्रीयते नात्मः परतः स्फति एव वः लक्ष्ये आलप्तकामं त्वां चिन्तया सबलं मुखम् एवं विकल्पितो राजन् विदुषा मुनिनापि सह प्रश्रया वणतो अप्यः प्रजाकामस्ततो मुनिं चित्रकेतुर्वाच भगवन् किं न वेदितं लभज्ञानसमाधिभिः योगिनं त्वस्तपापानां बहिरन्तः शरीरेषु तदापि पृच्छतो ब्रूयाम ब्रह्मण्यात्मनि चिन्तितं भवतो विदुषश्चाभिः चोदितस्तत् अनुज्ञया लोकपालिरभिव्रत्याः साम्राज्य ऐश्वर्य सम्पदः न नन्तयन्त्याप्रचं मां शत्रुकामम् इवापरे तदपाहि महाभागः पूर्वैः सह गतमतमः यदा तरेम दस्तारं व्रजया यत्ते विदेहिनः। श्रीशुकोवाच इत्यतितः स भगवान् कृपालुर्ब्रह्मणः सुतः शवयित्वा चरुं त्वाष्टारम् आर्यजित् विभुः ज्येष्ठाषष्ठया राज्ञः महिषीनं च भारत नाम्ना हृदयतिस्तस्मै यक्षशिष्टमदातजः अदाहं नृपतिं राजन् भविदैकस्तवात्मजः अश्वशोकप्रदस्तुप्यमिति ब्रह्मसुतो ययुः साविदत् प्रसन्नादेव चित्रकेतुराधारयत् गर्भं कृतत्युति देवी कृत्तिकाग्नेरिवात्मजं तस्याः अनुदिनं गर्भः शुक्लपक्ष इवोडभः वावरदेः स्वरसेनेशे तेजसा
अवृतस्वरसेनेश तेजसा सनकिर्नृप अधकाल उभावृत्ते कुमारः समचायतः जनयन् स्वरसेनानां शृण्वतं परमं मुदम् हृष्टो राजः कुमारस्य स्नातः सुचिरालं कृतः वाचयित्वा आशिषो विप्रः कारयामास जातकम् देव्यः हिरण्यं रजतं वासांस्य आभरणानि च रामान् हयन् गजन् प्रादात् तेरणाम् अर्पुतानि षट् अवर्षकामम् अन्येषां सज्जन् इव देहिनां धन्यं यशस्यम् आयुष्यं कुमारस्य महामनाः गच्छलप्ते अधराजस्य स्तनये अनुदिनं पितुः यथा निष्पस्य कृच्छ्राप्ते धने स्नेहो अन्ववर्तते मादस्तु आदितराम वत्रः स्नेहो मोह समुद्भवः प्रदत्तदेहे सपत्तेनां प्रजाकामज्वरो अभवत् चित्रगोदर आदिप्रेदिर् यदा द्वारे प्रजापतिः न तथान्येष सज्जक्ते बालं लालयदो अन्वहं ता पर्यदप्यन् आत्मानं गर्हयन्त्यो अप्यसूयया आणपत्येन दुःखेनः राज्ञो अनादरणेन च देहप्रजां स्त्रियं पापं प्रत्युश्चाग्रह सम्मदां सुप्रजाभिः सपत्तिभिः दासिभिः तिरस्कृतां दासिनं कोणतः सन्तापः स्वामिनः परिचर्ययाम् अभीष्टमरप्तमाननं दासीव दुर्भगः एवं सन्दह्यमाननं सपत्न्यः पुत्रसम्पदा राज्ञो असम्मदवृत्तिनं त्वेत्वेषो बलवान् अभूत् वेत्वेषु नष्टमतयः स्त्रियः दारुणचेतसः करं तदुः कुमाराय दुर्मर्षा नृपतिं प्रति यदेत्तिथिरजानन्ति सपत्नीनाम् अहं महत् सुप्त एवेति सञ्चिन्त्य निरीक्षः व्यचरत् गृहे शयानं सुचिरं बाणम् उपतार्य मनीषिणीं वक्त्रमाणय मे वक्त्र इति रात्रिम् अचौति यत् स शयानम् उपप्रजः दष्टः चोत्तारलोचनं प्राणन्द्रियात्मविस्त्यक्तम् हादास्मित्या अवदद्भुवि तस्यस्तथा अगर्ण्यः पुरुषादुरं स्वरं वरन्त्या परां यामुर उच्चकैरवि प्रविश्य रग्निः त्वरया आत्मचान्तिकं तदर्श बाणं सकसा मृतं सुतं अपादवमोह परिवर्तया शुचः मुमोह विप्रष्ट शिरोरुहां परां तद नृपान्तपुरवर्तिनो जनः नरश्च निशम्य रोदनम् आहत्य तुल्यव्यसनाः सुदुःखिताश्च बलिगम रुरुदुः कृताकसः श्रुत्वा मृतमवत्रमाल आरक्षितान्तकं विनष्टदृष्टिः प्रवदन् स्खलन् पदी स्नेहणबन्धैदीतया सचा वृषम विमूर्छितः अणुप्रकृतिर्त्यजैर्वृतः अपादबालस्य च पादमूलः मृदस्य शिरोरुहां परः तीर्घं ससन् पुष्पकलोपरोदनरोदः निरुत्तकण्ठः न शशाक भाषितं पदिं निरीक्ष्योरु सुचार्पितं तदा मृदं च बालं सुतमेकसन्ततिं ज्ञानस्य रक्ति प्रकृतेश्च हृत्रजं सदि तथा न वरलाभचित्रताः स्तनत्वयं कुङ्कुमखन्दमण्डितं निषिञ्चति साञ्जनबाष्पबिन्दुभिः विहृर्य केशण विकलसज सुदम सुशोच चित्रमकुरदीव सुस्परम् अहो विदस्तम् अतीव बालिशो यस्त्वात्मसृष्ट्यप्रतिरूपमीहसे परे अनुजीवत्यपरस्य या विवर्यश्चेत्त्वमसि ध्रुवपरः न हि क्रमश्चेद्दिह वृत्तिजन्मनोः शरीरिणम् अस्तुः तदा आत्मकर्मभिः यः स्नेहपाशो नजसर्गवृत्तये स्वयं हृदस्ते तमिमं विवृच्यसि त्वं तातनर्कस्य च मम कृपणामनाथां त्यक्तुं विचक्ष्वः पितरं तव शोकदत्तम् अञ्जस्तरं भवदप्रजदस्तरं यत् त्वान्तं न याह्यकर्णेन यमेन दूरम् उत्तिष्ठता दत्त इमे शिशवः वयस्यास्त्वाम् आह्वयन्ति नृपनन्तन संविहर्तम् सुतश्चरं ह्यशनया च भवान् फलितः मुक्ष्वः स्तनमपिपः शुच अहरन् नः स्वकाणां
अहम दनुज दतृषे हदमं कला ते मुक्तस्फिदमं मुदितवीक्षणम् आननाब्जं किं वा कदः अस्य पुनरन्वयम् अन्यलोकं नेद अकर्णेन न शृणोमि कलागिरस्ते शुष्कोवाच बलवन्त्या प्रथमपत्रमिति चित्रविलापनिः चित्रकृतवृषं दत्तः मुक्तखण्डो रुरोधः तयोर्बलपदो सर्वे तम्पत्य तदनुव्रतः तदुस्म नरा राज्यः सर्वमासीत् अचेतनम् एवं कस्मलम् आपन्नम् अष्टसङ्ख्यम् अणाय गम्य ज्ञात्वाङ्गिरा नाम मुनिराजगाम सदा नारदः श्रीहरि नमः शरणं शरणं गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ पञ्चदशाध्यायः श्रीशुकोवाच ऊषितुर्मुदकोपान्तः पतितमृतकोपमं सौहाविबोधं राजानं बोधयन्तव सुदुक्तिभिः क्व अयं स्यात् तपः राजेन्द्र भवान् यमानुशोषति तं चास्य कथमः सृष्टव पुरेदानीं मदं परं यथा प्रयान्ति संयान्ति स्रोतवेगेन बालुकाः संयुज्यन्ते वियुज्यन्ते तदा कालेन देहिनः यदा दानासु वै दानाः भवन्ति न भवन्ति च एते बोधेषु बोधनैः चोदिता निश मायया अयं च त्वं च ये चैमेः तुल्यकालाश्चराचरः जन्ममृत्युर्यतः पश्चात् प्राङ्नैव मधुनापि भोः बोधबोधानि बोधशः सुजत्यावति हन्ति च अस्तुतन्त्रे अनपेक्षा अपि बालवत्ते देहेन देहिनः राजन देहादेहो अभिजायते विजायते वे यदा बीजं देह्यत्त इव शाश्वतः देहे देहि विभागो अयम् अविवेककृतः पुरः जाति व्यक्ति विभागो अयम यदा वस्तुनि कल्पितः शिशुवाच एवम् आश्वासितो राजः चित्रकेतुर्तिजक्तिभिः प्रमृज्य पाणिनः वक्त्रम् आदिम्लानम् अभाषत राजवाच कौयवम ज्ञानसम्पन्नव महिष्ठव च महीयसम् अवधूतेन वेषेण गूढाभिः समागतौ चरन्ति श्रवणः कामः ब्राह्मणः भगवत्प्रियः मातृशां प्राप्यभूत्य नम बोधयोन्मत्तविलिङ्गिनः प्रमारणादः रुपुरङ्गिरः देवलो असितः अवान्तरतमः व्यासः मार्कण्डेयो अध गौतमः वसिष्ठभगवान् रामः कपिलः बादरायणिः दुर्वासा याज्ञवल्क्यश्च जादुगर्ण्यस्तथा आर्यणिः रामसश्चवणो ततः आसुरिः स पतञ्जलिः ऋषिर्वेदशिरा बुद्धिः मुनिः पञ्चशिरास्तदा हिरण्यनाभः कौसल्यः सुतदेव ऋतध्वजः एते परे च सिद्धेशः चरन्ति ज्ञानहेतवः तस्मात्यवं ग्राम्यपशोर्मम मूढदय प्रभु अन्यतमसि मग्नस्य ज्ञानदीप उदीर्यतां शिशुवाच अंगिरा उवाच अहं ते पुत्रकामस्य पुत्रदो अस्मि अंगिरा एष ब्रह्मसदः साक्षात् नारदो भगवान् ऋषिः एतन्तं पुत्रसौगेन भग्नं तमसि दुस्तरेः आददर्हम् अनुस्मृत्य महापुरुषगोचरम् अनुग्रहाय भवतः प्राप्ता वां विह प्रभो ब्रह्मण्यो भगवद्भक्तः नावसीदितुम् अर्हति तदैव ते परम ज्ञानं ददामि गृहमागतः ज्ञात्वान्या अभिनिवेशं ते पुत्रमेव तथा वहम् अधुना पुत्राणां दाभो भवदैव अनुभूयते एवं तारागृहरायः विविधैश्वर्यं सम्पतः शब्दादयश्च विषयश्चल राज्यविभूतयः महिराज्यं बलं कोशः प्रत्यामात्य सुहृज्जनः सर्वाभिः स्वरसेने मे शोकमोहभयार्तितः गान्धर्वनगरप्रख्यः स्वप्नमाया मनोरथः दृश्यमाणान् विनात्येन न दृश्यन्ते मनोपवः कर्मविद्यायुधो नानाकर्माणि हि मनसा अभवन् अयं हि देहो द्रव्यज्ञानक्रियात्मकः देहिनो विविधक्लेशं सन्तापकृत् उदाहृतः तस्मात् स्वस्थेन मनसः विभ्रस्यः गतिमात्मनः त्रैतेः त्रिवार्तविश्रम्भं तेजोपशममाविश अर्धवाच एनां मन्त्रोपनिषदं प्रदेश्य प्रयतो ममः यां तारयन् सप्तरात्रान्ते अष्टासङ्कर्षणं प्रभुमं यत्पादमूलम् उपसृत्य नरेन्द्रपूर्वे सर्वादयो ब्रह्ममिमं तृतीयं विसृज्य सत्यस्तदीयम् अधिकं महित्वं प्रावुर्भवान् अभि परं न चिरातु वैदि श्री हरे नमः शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द।
अथ षोडशोऽध्यायः। श्रीशुकोवाच अथ देवर्षिराजन् संवरेदं सुपात्मजं दर्शयित्वेदि होवाच ज्ञादिनम् अनुशोचताम्। नारदवाच जीवात्मनः पश्यवर्तन्ते मातरं पितरं च देहे सुहृदः बान्धवस्तप्तः शुचास्तत्कृतया पृशम् काले वरम स्वमावेश्यः शेषमायुः सुहृद्वृतः वंशः बहान् पितृप्रतान् अधिदिष्ट नृपासनम्। जीवोवाच कस्मिन् जन्मन्यमे मह्यं पितरो मातरो अभवन् कर्म प्राप्यमाणस्य देवदिज्ञयोनिषु बन्धुत्यादि अरिमध्यस्थ मित्रो उदासीन वित्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मृतः यथा वस्तूनि परिपन्यानि हि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु कर्तुषु नित्यस्यार्थस्य सम्बन्धः क्षणित्यः दृश्यते दृशुः यावत्यस्य हि सम्बन्धः ममत्वं तावदेव हि एवं योनिगतः देवः स नित्यः निरहङ्कृतः यावत्यत्रोपलप्येतः तावत् स्वत्वं हि तस्य तत् एष नित्याव्ययः सूक्ष्मः एष सर्वाश्रयः सदृक् आत्ममाया गुणैर्विश्वम् आत्मानं सृजति प्रभुः न ह्यस्य आदिप्रियः कश्चन न प्रियः स्वबलो अभिवा एकः सर्वधियां दृष्टः कर्तॄणां गुणदोषयोः आदत्त आत्मा हि गुणं न दोषं न क्रियाबलम् उदासीन वदासीनः पराबरद्रहीश्वरः। श्रीशुकोवाच इत्युक्ते गतो देवः ज्ञातयस्तस्य देह ततः विस्मृता मुमुक्षुः शोकं चित्वः आत्मस्नेहः शृङ्खलां निहत्य ज्ञातिः ज्ञाते देहं कृत्वोचिता क्रियः तत्यजतश्चजं स्नेहं सौखमोहभयार्तितं बालज्ञः पीडितस्तत्र बालहत्याहतप्रभाः बालहत्याव्रतं चरब्राह्मणे निरूपितं यमनाय महाराज स्मरन्त्यत्वचपाशितं स एतं प्रतिपत्तात्मः चित्रकेतत्वजक्तिभिः गृहान्तकूपान् निष्क्रान्तः सरपङ्काधिपत्यः कालिन्त्यं विधिवत् स्नात्वः कृतपुण्यजलक्रियः मौनिनः संयतप्राणो ब्रह्मपुत्रौ अवन्तत आय तस्मै प्रपन्नाय भक्ताय प्रेतात्मनेः भगवन्नारदप्रीतः विद्यामेताम् उवाचः ओं नमस्तभ्यं भगवते वासुदेवाय धीमहि प्रत्युम्नाय निरताय नमः संकर्षणाय च नमः विज्ञानमाताय परमानन्तमूर्तये आत्मरामाय शान्ताय निवृत्तत्वैतदृष्टये आत्मानन्दानुभूत्यैव बुद्ध्यैव न्यस्तशक्त्योर्मये नमः ऋषिकेशाय महदे नमस्ते विश्वमूर्तये अशस्योपरदे अप्राप्य ये येगो मनसा सह अनामरूपचिन्मात्रः स्वाजन्न सतसत्परः यस्मिन्निदं यतश्चदं तिष्ठत्यप्येति जायते मृण्मयेष्विव मृज्जादिस्तस्मै ते ब्रह्मणे नमः यन्न स्पृशन्ति न विदुर्मनोबुद्धिन्द्रियासवः आन्तर्बहश्च विदतं व्योमवत्तन्नदो अस्म्यहं देहेन्द्रियप्राणमनो धियो अमी यदं सवितां प्रचुरन्ति कर्मसु नैवान् यतः लोहमिवा प्रदत्तं स्थानेषु तत् त्रष्टपदेशं मेदि। ओं नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सकलसत्पद परिव्रढन् निखिलकर कमलकुट्मलम् उपलालित चरणारविन्दयुगलं परमेष्टिन्नमस्ते। शिशुवाच भक्तायैतं भ्रवणः विद्यामादिश्य नारदः अयावङ्करसा साकं तामः स्वायम्भुवं प्रभो चित्रकेतुस्तु विद्यां ताम यदः नारदभाषितां धारयामास शब्दहम् अभक्षः सुसमाहितः अदस्य शब्दरात्रन्ते विद्ययः दार्यमाणयः विद्याधराधिपत्यं स लेभः अप्रतिहतं नृपः अतः कतिपयाहोभिर्न विद्येतमनो गतिः जहमदेवदेवस्य शेषस्य शरणान्तिकं मृणालगौरं श्रीवाससं स्वरत् किरीटकेयूरखडित्र कङ्कणं प्रसन्नवक्त्रारुणलोचनं मृदम् अदर्शसिद्धेश्वरमण्डलिः प्रभुं तत्तर्षणत्वस्त समस्तकिल्बिषः स्वच्छामलान्तकर्णो अप्ययान्मुनिः प्रवृत्तभक्त्या प्रणयाशुलोचनः प्रहृष्टरोमाणम् अदादिपुरुषम्
स उत्तमश्लोकपदाब्ज विष्टरम लोकपदाब्ज विष्टरम प्रेमश्लेषैरपमेह यन्मुहुः प्रमोपरुत्ताखिल वर्ण निर्गमोः नैवाशकत्वं पशुमीडितं चिरम तदव समाधाय मनोः मनीषयः पपाशयेतत् प्रतिलप्तवाकसौ नियम्य सर्वेन्द्रिय बाह्यवर्तनं जगद्गुरुं सात्वत शास्त्रविग्रहं शतकेन्द्रवाच आयुधजतः सममदिभिः साधुभिर्भवान् जितात्माभिर्भवता वशितास्तः अभि च वशदाम अहमात्मनमन्य आत्मदो अधिकरणः दव्यवः कलुः भगवन् जगदुदयस्थिति लयादीनि विश्वसुजंस्ते अंशांशस्तत्र वृषः स्पतन्ते पृथक् अभिमत्यां परममहदोस्त्वम् आत्यन्तरवर्ती त्रयी विद्रह आदवन्ते अभि च सात्वाणं यत् ध्रुवं तदेव अन्तराले अभि शित्यादिभिर्येषः किलाव्रतः शब्दभिर्दशगुणोत्तरैराण्डकोशः यत्र पदत्यनुकल्प सहाण्डकोटिभिर्स्तदन्तः तदन्तः ऋषियतृषो नरपशवः यः उपासते विभूतिर्न परं त्वां देशम् आशिष ईशः तदनः विनश्यन्ति यथा राजकुलं कामदीयस्तैः रचितः न परमः विलोहन्ति यतः करं बेचानि ज्ञानात्मन्यगुणमये गुणमये गुणगणस्यः द्वन्द्वजालानि जितमजितः ततः पपतः यथा आह भागवतं धर्ममाणवत्यं निष्कञ्चना ये मुनयः आत्मरामः यमुपासते अपवर्गाय विषममदिर्न यत्र नृणां त्वम् अहमिति मम दवेदिच्छ यदन्यत्र विषमदिया रचितो यः स अभिसत्त शयिष्णुरधर्मबहुलः क क्षेमः निजपरयोः विखयानात्मः स्वपरद्रोह धर्मेण स्वद्रोहात् दभः कोप परसंवीडया च तथा धर्मः न व्यभिचरति तवेक्षः ययः क्षपिहितो भागवतो धर्मः सरसत्त्वकतम्बेषु अप्रदक्यदियः यमुपासते त्वाद्यः न हि भगवन् अघटितमिदं तत्तर्शनां अखिलपापक्षयः यन्नाम सकृतश्रवणात् पुल्कसको अभिविमुच्यते संसारात् अद भगवन् वयमदनः तत् अवलोकं परिमृष्टाशयमलां सरऋषिणः यदोदितेः तावकेन पदमञ्चता भवदिः विदितमनस्तमस्तं तव जगदात्मनः जनिरिहाचरितम् विज्ञाव्यं परमगुरोः क्रियतिवः सविदुर्युधिः कत्योदिः नमस्तभ्यं भगवतेः सकलजगत्स्थितिलयोदयेशाय द्रवसित आत्मकतयः कुयोखिनम पितः परमहंसाय यं वहि स्वसन्तमनु यस्वसुजः स्वसन्तिः यं चेकितानम् अनु चित्तयः उच्चगन्ति भूमण्डलं सर्षपायिति यस्य मूर्तिः तस्मै नमः भगवते अस्तु सहस्रमूर्त्ने श्रीशुवाच संस्ततः भगवान् एवम् आनन्दस्तु तमभाषत विद्याधरपदिं प्रीतिश्चक्रकेतुं कुरुत्वः श्रीभगवानुवाच यन्नारदाङ्गिरोप्यां ते व्याहृतं मे अनुशासनं संस्कृतासि तया राशन व्यत्ययः दर्शनाश्च मे अहं वहि सर्वबोधानिः बोधात्मा बोधपावनः शब्दब्रह्म परं ब्रह्म ब्रह्मो ममो वे शाश्वती तनुं लोके विदतम् आत्मानं लोहं चात्मनि सन्ततम् उभयं च मया व्याप्तं मयि चैव वयं कृतं यदा सशुप्तः पुरुषः विश्वं पश्यति चात्मनि आत्मनव्यकते शस्तम मन्यते स्वप्नावुत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञायः तद्द्रष्टारं परं स्मरेत् येन सुप्रसिद्धपुरुषः स्वापम् एतात्मनस्तदा सुगमनिर्गुणं ब्रह्म तमात्मानम् अपेहि माम् अवयं स्मरतः पुंसः तस्वापप्रतिबोधनयोः अन्वेदिव्यतिरिच्येदः तज्ज्ञानं ब्रह्म तत् परम्
यदि तत् प्रस्फुटं समद्भावं वर्णमात्मनः ततः संसारः तस्याः देहो मृतिर्मृतिः तत्यह मानुषं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानुज्ञानबुद्ध्यतः न क्वचित् चमम् आप्नुयात् स्मृत्वेहायां परिक्लेशं ततः फलविपर्ययम् अभयं चाप्यानि हायं सङ्कल्पात् विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वादे सदम्बति क्रियः ततः अनिवृत्तिरप्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्ययं वत्वः तन्द्रवं विज्ञापिमानिनाम् आत्मनश्च कथं सूक्ष्मस्थानत्रय विलक्षणाम् पृष्ठसदाभिर्मात्राभिर्निर्मुक्तः स्त्वेन तेजसा ज्ञानविज्ञानसन्तुष्टः मद्भक्तः पुरुषो भवेत् यदा वनेव मणिजर्य योगनैपुण्यं बुद्धिभिः स्वातः सर्वात्मना ज्ञेयो यत् परात्मैकदर्शनम् त्वमेतच्छत्रयः राजन् अप्रमत्तो वच मम ज्ञानविज्ञानसम्पन्नो धारयन्नाश सिद्ध्यसि श्रीशुकोवाच आस्वास्य भगवान् नित्यं चित्रयेदं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततश्चान्तर्तते हरिः इति श्रीमद्भागवते महापुण्यपारमस्य संहितायां षष्ठस्कन्धे चित्रकेतो परमात्मदर्शनं नाम षोडशाध्यायः। श्रीहरिनमः शरणं गोपिकार्जुनस्मरणं गोविन्द गोविन्द।